सर्वेभ्यो नमो नमः। ब्रह्मालवालं भुवनैकपालं यशो विशालं शिशुपालकालं संसारमायामतिमोहजालं बालं मुकुन्दं शिरसा नमामि। नीलाम्बुजश्यामलकोमलाङ्गं सीता समारोपितवामभागम् पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम्। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तातुल्यं श्रीराम नाम वरानने। धन्यवादाः। नमो नमः। धन्यवादाः महोदयाः। इदानीम् अहम् अस्मिन् कार्यक्रमे ये अतिथयः आगतवन्तः सन्ति तेषां परिचयं कारयितुम् इच्छामि। अहम् एतेषां महोदयानाम् अतिथीनां परिचयं कारयामि। तेषु अतिथिषु मुख्यातिथयः ये महोदयाः सन्ति ते महोदयाः सन्ति श्रीमन्तः डॉक्टर प्रोफेसर गंगाधर पंडा महोदयाः। एते महोदयाः सम्प्रति अत्रैव झारखण्डे कोल्हान विश्वविद्यालय चायबासायां कुलपतयः सन्ति। ततः पूर्वम् एते महोदयाः सम्पूर्णानन्द संस्कृत विश्वविद्यालये वाराणस्यां पुराणे इतिहास विभागे अध्यक्षपदम् अलम् कुर्वन्तः आसन्। पुनः एते महोदयाः अत्र कोल्हान विश्वविद्यालये द्वितीयं वारं कुलपतिपदम् अलम् कुर्वन्तः सन्ति। इतः पूर्वम् एते महोदयाः श्री जगन्नाथ संस्कृत विश्वविद्यालयः श्रीविहारः पुरी उड़ीसायां कुलपतयः आसन्। एते महोदयाः सम्पूर्णभारतस्य विविधेषु स्थानेषु विविधेषु श्रेष्ठपदेषु विराजमानाः आसन् पूर्वं। पुनः एते महोदयाः भारते सम्पूर्णभारते संस्कृत क्षेत्रे अन्येषु क्षेत्रेषु चापि मूर्धन्यः विद्वांसः सन्ति। अहम् एतान् महोदयान् अत्र अस्मिन् कार्यक्रमे सादरं स्वागतं व्याहरामि, स्वागतं करोमि। पुनः अस्मिन् अद्यतन कार्यक्रमे ये विशिष्टातिथयः सन्ति ते महोदयाः सन्ति श्रीमन्तः जपेश वन्दोपाध्याय महोदयाः। एते महोदयाः सम्प्रति टाटा हितैची कंस्ट्रक्शन इक्विपमेंट कंपनी खड़गपुरे उपमहाप्रबंधक रूपेण कार्यं कुर्वन्तः सन्ति। यद्यपि एते महोदयाः अभियन्तारः सन्ति तथापि एतेषां महोदयानां संस्कृतं प्रति महती रुचि वर्तते। अहम् एतान् महोदयान् अत्र अस्मिन् कार्यक्रमे हार्दं स्वागतं व्याहरामि। पुनः अत्र अस्मिन् कार्यक्रमे ये अध्यक्षरूपेण अध्यक्षपदम् अलम् करिष्यन्ति ते महोदयाः सन्ति अस्माकं गुरुवः। अस्माकं अत्र येषाम् अध्यक्षत्वेन यः कार्यक्रमः भविष्यति ते महोदयाः सन्ति सम्मान्याः राष्ट्रपतिसम्मानिताः प्रोफेसर डॉक्टर चंद्रकांत शुक्ल महोदयाः। एते महोदयाः वयम् एभिः महोदयैः परिचिताः एव स्मः। एते महोदयाः पूर्वं रांची विश्वविद्यालय रांच्यां पूर्वविभागाध्यक्षाः आसन्। ततः पूर्वं महोदयाः एते कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालय दरभंगायां बिहारे प्रतिकुलपतयः आसन्। पुनः इदानीम् एते महोदयाः उत्तरपूर्वक्षेत्रस्य क्षेत्राध्यक्षाः सन्ति संस्कृतभारत्याम्। अहम् एतान् महोदयां हार्दं स्वागतं व्याहरामि। पुनः अस्माकं मध्ये संस्कृतभारती झारखण्डस्य प्रान्ताध्यक्षाः महोदयाः उपस्थिताः सन्ति। ते महोदयाः सन्ति माननीयाः मम गुरुवः डॉक्टर ताराकांत शुक्ल महोदयाः।
एते महोदयाः सम्प्रति विनोबा भावे विश्वविद्यालये मानविकी संकायाध्यक्षाः संस्कृतविभागाध्यक्षाः चापि सन्ति इदानीं महोदयाः। पुनः अस्मिन् कार्यक्रमे ये ज्येष्ठाः श्रेष्ठाः उपस्थिताः सन्ति संस्कृतभारत्याः ये केऽपि कार्यकर्तारः अनेकेषु पदेषु विराजमानाः ये श्रेष्ठाः मम उपरि स्थिताः कार्यकर्तारः सन्ति, मम मित्राणि चापि सन्ति, तेषां सर्वेषाम् अत्र अस्मिन् कार्यक्रमे अहं स्वागतं व्याजहरामि। पुनः इतः परम् अहं ये अध्यक्षपदे विराजमानाः सन्ति ते महोदयाः प्रोफेसर् डॉक्टर चन्द्रकान्त शुक्ल महोदयम् अहं निवेदयामि यत् एषः कार्यक्रमः अग्रे अहं वर्धयितुम् इच्छामि, अतः आज्ञाम् इच्छामि महोदयाः। आम्, धन्यवादाः महोदयाः। इदानीम् अहं संस्कृतभारती झारखण्ड द्वारा आयोजितस्य संस्कृतसप्ताहस्य अद्य अन्तिमे दिने अस्यां व्याख्यानमालायां प्रथमतया वयं व्याख्यानं शृणुमः। ते महोदयाः सन्ति सम्माननीयाः श्रीमन्तः जपेश वन्द्योपाध्याय महोदयाः। तेषां कृते अद्यतनविषयः यदस्ति सः विषयः अस्ति संस्कृतं प्रौद्योगिकी च। संस्कृतं प्रौद्योगिकी च एतं विषयं एभिः महोदयैः इदानीं व्याख्यायितं भविष्यति। एषः विषयः इदानीम् अहम् एतान् महोदयान् सादरं प्रार्थयामि, निवेदयामि। महोदयाः। श्री गुरवे नमः। श्री परमात्मने नमः। संस्कृत भारत्याः ये वरिष्ठजनाः सन्ति, ये च संस्कृत भाषा प्रेमिणः, अपि च ये संस्कृत भारत्याः कार्यकर्तारः सन्ति, सर्वे भगिन्यः भ्रातरश्च सर्वेभ्यो नमो नमः। अगस्त मासस्य एकदिनाङ्कतः बहु उत्तमकार्यक्रमाः अभवन्। अस्यां शृङ्खलायाम् अद्य एतत् सम्बोधनम् अस्ति। अद्य विषयः संस्कृतं प्रौद्योगिकी च। संस्कृतभाषायां ज्ञानस्य या शाखाः सन्ति सर्वाः विद्यमन्तः। सर्वे शाखाः, प्रौद्योगिकी अपि, विज्ञानमपि, भौतिकविज्ञानमपि, आध्यात्मिकता अपि, सर्वं संस्कृतभाषायाः भारतवर्षे पुरातनकाले उच्चशिक्षा सदैव अभवत्। उच्चशिक्षा संस्कृतभाषायाम् एव अभवत् पुराकाले। अधुना यथा आङ्ग्लभाषायां भवति। यदा यूरोपियन् जनाः अत्र आगतवन्तः तत्पश्चात् भारतवर्षे उच्चशिक्षा भाषायां भवति, अद्यापि भवति। पुराकाले संस्कृतभाषायां सर्वा शिक्षाः अभवन्। संस्कृतभाषायां प्रौद्योगिकी अथवा भारतीय प्रौद्योगिकी ज्ञानम् एकमस्ति। पुराकाले भारतवर्षे यत् प्रौद्योगिकी ज्ञानम् आसीत् तस्य विषये अद्य किञ्चित् वक्ष्यामि। एक प्रेजेंटेशन् अपि अस्ति। अहं स्क्रीन् शेरिङ्ग् करोमि। अन्या कोऽपि स्क्रीन् शेरिङ्ग् अधुना करोति। सुदीप्तकुमार करन्। सम्भ्रमेण सम्भवतः स्क्रीन् शेरिङ्ग् भवति।
दृश्यते वा? आं महोदय, दृश्यते। अस्तु। प्रेजेंटेशन् मध्ये आङ्ग्लभाषायामेव लिखितमस्ति। अहं वदामि संस्कृतभाषायामेव, प्रेजेंटेशन् मध्ये आङ्ग्लभाषायामेव अस्ति। फुल् स्क्रीन् करोमि। संस्कृतं प्रौद्योगिकी च अथवा टेक्नोलॉजी इन एन्शियंट भारत। अहं भारत वदामि। आङ्ग्लभाषायामपि भारत एव लिखितम्, इंडिया न लिखितम्। किमर्थम्? इंडिया तु अधुना यत् भौगोलिक मैप् अस्ति, यत् मानचित्रमस्ति, तत् इंडिया अस्ति। किन्तु यदा भारत कथ्यते तदा साउथ ईस्ट एशियातः ईरान पर्यन्तं, पारसदेशपर्यन्तं सम्पूर्णम् आर्यवर्त आसीत् पुराकाले, तदेव भारतवर्ष। यदा प्रौद्योगिकी विषये वदामि, संस्कृत ज्ञान विषये वदामि, तदा भारतवर्षे किं ज्ञान आसीत् तद् विषये वदामि, सम्पूर्ण भारतवर्षे। अतः भारत शब्दस्य प्रयोगम् अत्र क्रियते। इंडिया शब्देन केवल आधुनिक इंडिया भविष्यति। मम न अहं न वदामि, अहं भारत वदामि। अद्य ये विषयाः सन्ति ते प्रथमतः भारतीय ज्ञानधारा अपि च भारतीय शिक्षा पद्धति। एषः प्रथमः विषयः। कस्यां ज्ञानधारायां प्रौद्योगिकी ज्ञानं वर्तते, कीदृशं शिक्षा पद्धति आसीत् तद्विषये किञ्चित् वदामि प्रथमतः। तत्पश्चात् वदामि कतिपय उदाहरणानि। सिविल इंजीनियरिंग, शिप बिल्डिंग, मशीनिंग, मेटलर्जी, स्टील मेटलर्जी, नैनो टेक्नोलॉजी, सर्जरी अपि च अन्याः क्षेत्राः। मम प्रेजेंटेशन दृश्यते वा सर्वान्? न दृश्यते महोदय, प्रेजेंटेशन् न दृश्यते। न दृश्यते। अन्या कापि प्रेजेंटेशन ऑन कृतवती आगच्छति अधुना? न महोदय, न आगच्छति। न महोदय, न आगच्छति। न पूर्वं दृश्यते स्म, न आगच्छति। आम्, अन्यः कोऽपि स्क्रीन् शेरिङ्ग् ऐकान् कृतवान्, अतः एतत् गतः। अहं पुनः करोमि। आम्, इदानीं दृश्यते, किन्तु पुनः गतः। अन्ये जनाः कृपया स्क्रीन् शेरिङ्ग् ऐकान् न प्रेस् करोतु। कोऽपि यदि प्रेस् करोति तर्हि एतत् गमिष्यति। कृपया निवेदनम् अस्ति, कोऽपि अन्यः न कुर्वन्तु, अन्ये केऽपि न कुर्वन्तु स्क्रीन् शेरम्। आगतं महोदय। अस्तु। न आयाति। न आगतमस्ति। आगतम् आगतम्। आम् आगतम्, इदानीम् आगतमस्ति। अस्तु। तो अद्य विषयाः सन्ति। प्रथमतः भारतीय ज्ञानपद्धतिः, भारतीय शिक्षापद्धतिः च। तत्पश्चात् वदिष्यामि कतिपय उदाहरणानि प्रौद्योगिकी क्षेत्रे पुराकाले भारते किम् अभवत्। सिविल इंजीनियरिंग एंड आर्किटेक्चर, शिप बिल्डिंग, मशीनिंग ऑफ हेवी ऑब्जेक्ट्स, मेटलर्जी, स्टील मेटलर्जी एंड नैनो टेक्नोलॉजी, सर्जरी,
यद्यपि सर्जरी तु इंजीनियरिंग मध्ये न गण्यते तथापि किञ्चित् वदामि सर्जरी विषये अन्यक्षेत्राः च। तत्पश्चात् वदामि यत् एतेषु क्षेत्रेषु यदा भारतवर्षे उन्नतं ज्ञानम् आसीत् तर्हि भारतस्य आर्थिकव्यवस्था अपि उन्नतं भवेत्। तादृशम् आसीत् वा? वयं पश्यामः भारतस्य आर्थिकव्यवस्था पुराकाले कीदृशा आसीत्, अपि च सामाजिकव्यवस्था कीदृशा आसीत्। तत्पश्चात् वयं द्रक्ष्यामः यत् पुराकाले चेत् उन्नतम् आसीत् एतत् ज्ञानम् अद्य किम् अभवत्, कुत्र गतं सर्वं ज्ञानं, कथं सर्वं विलुप्तम् अभवत्, एतद्विषये किञ्चित् वदिष्यामि। तत्पश्चात् वदिष्यामि कथं तत् प्रौद्योगिकी ज्ञानं, भारतीय ज्ञानं पुनः आगन्तुं शक्यते। अद्य एते विषयाः सन्ति। प्रथमतः भारतीय ज्ञानपद्धतिः, भारतीय शिक्षापद्धतिश्च। भारतीय ज्ञानधारा कीदृशा आसीत्? भारतीय ज्ञानधारा सर्वदा ईश्वरत एव आगच्छति। पाश्चात्यदेशे या ज्ञानधारा सन्ति तत्र मनुष्याः निजप्रयासेन निजबुद्ध्या किञ्चित् ज्ञानम् आप्तुम् इच्छति, आप्तुं प्रयासं करोति। किन्तु भारतवर्षे तद् ज्ञानं तादृशं न। भारतवर्षे किम् अभवत्? ईश्वरतः सर्वं ज्ञानम् आगच्छति। ईश्वरः पुराकाले सृष्टिः परे किं करोति स्म? स ज्ञानं ददाति मानवसमाजे। कस्मै ददाति? ऋषिभ्यः। ऋषयः मन्त्रद्रष्टारः। सर्वं ज्ञानम् ईश्वरस्य समीपे अस्ति सर्वदा, शाश्वतं ज्ञानम्। ईश्वरः शाश्वतः, तस्य ज्ञानमपि शाश्वतः। तस्मात् शाश्वतज्ञानात् किञ्चित् ज्ञानं यत् मानवसमाजे प्रयोजनं, तत् ज्ञानम् ईश्वरः ददाति मानवसमाजाय, तस्य प्राकट्यं करोति। ईश्वरतः प्राकट्यं भवति, ऋषयः तद् ज्ञानम् आप्नुवन्ति, ते तदा तद् ज्ञानं ददन्ति निजशिष्येभ्यः। ततश्च सम्पूर्णमानवसमाजे एतस्य ज्ञानस्य धारा प्रवहति। एषा भारतीय शिक्षा ज्ञानपद्धति, ज्ञानधारा। ईश्वरतः सर्वं ज्ञानमागच्छति। भगवद्गीतायां भगवान् वदति न, मत्तः सर्वं प्रवर्तते, अहं सर्वस्य प्रभवः, मत्तः सर्वं प्रवर्तते। सर्वं ततः एव आगच्छति। किन्तु वैदेशिकपद्धत्यां भौतिकज्ञानम् आध्यात्मिकज्ञानं च भिन्नाः। भौतिकज्ञानिनः ईश्वरं न स्वीकुर्वन्ति। ये तु वदन्ति ईश्वर नास्ति एव, निजप्रयासेन एव ज्ञानम् आप्तुम् इच्छन्ति, आप्तुं प्रयासं कुर्वन्ति। तत् ज्ञानधारा भिन्ना। सा धारा अधुना भारतवर्षे अपि अस्ति। आङ्ग्लभाषायां यत् ज्ञानं दीयते विद्यालये, कालेज मध्ये, किं दीयते? पाश्चात्यधारा। एषा धारा एव। यः पाश्चात्यविज्ञानं, पाश्चात्यप्रौद्योगिकीं पठन्ति, ते निरीश्वरवादिनः भवन्ति। ईश्वरविषये यदा किञ्चित् कोऽपि वदति तर्हि तस्य परिहासं क्रियते। श्रूयते वा किञ्चित्? आं महोदय, श्रूयते। सुविधा? अस्तु अस्तु श्रूयते महोदय। अस्तु अस्तु, अत्र किञ्चित् असुविधा अभवत्। तु भारतीयज्ञानधारा, अस्मिन् ज्ञानधारायां किं भवति? ईश्वरतः सर्वं ज्ञानम् आगच्छति। तत् ज्ञानं किं कथ्यते? अपौरुषेय कथ्यते। एतस्य ज्ञानस्य प्राकट्यं यद् भवति, ईश्वरः यस्य प्राकट्यं करोति, तद् ज्ञानम् अपौरुषेयं ज्ञानम्। अपौरुषेयः कः अर्थः एतस्य? पौरुषं न कृत्वा यत् ज्ञानं वर्तते तत् ज्ञानम् अपौरुषेयम्। पौरुषः अर्थात् प्रयासः, effort, a human effort when we get something, that is paurusheya. Without paurush, without effort, apaurushaya. एतद् ज्ञानम् अपौरुषेयं ज्ञानं, शाश्वतज्ञानम् ईश्वरतः आगच्छति।
तद् ज्ञानं कुत्र वर्तते? शास्त्रेषु वर्तते। तो शास्त्रवाणिः ईश्वरवाणिः। अपि च अपौरुषेय ज्ञानसम्बन्धी किञ्चित् लिखितमत्र। अपौरुषेयं ज्ञानं पुराकाले यदा सृष्टिर्भवति तदा एव एतस्य प्राकट्यं भवति। अपौरुषीय ज्ञानस्य द्वाशाखा। अस्यां भौतिकज्ञानमपि विद्यते, आध्यात्मिकज्ञानमपि विद्यते। तौ न भिन्नौ। अपि च अपौरुषेयज्ञानं सम्पूर्णमानवसमाजस्य हितार्थम् एव। सम्पूर्णमानवसमाजस्य। अपि च अपौरुषेयज्ञानं कथं दीयते? एतत् अपौरुषेयया भाषया दीयते। सा भाषा का? सा भाषा संस्कृतभाषा। संस्कृतभाषा अपौरुषेयभाषा। मानवसमाजे या भाषा अस्ति ता सर्वाः अत्र मनुष्येण सृष्टा भाषा। अतः सा भाषा परिवर्तनशीला। हिंदी भाषा पश्यतु, वंगे भाषा पश्यतु, आंग्ले भाषा पश्यतु, जर्मन भाषा पश्यतु। समये कालक्रमे भाषायाः स्वरूपः परिवर्तते। अद्यतन या हिंदी भाषा वयं वदामः 200 वर्ष पूर्वे तस्य स्वरूप भिन्न आसीत्। सर्वा भाषाः परिवर्तनशीलाः। संस्कृत भाषायाः स्वरूपम् एकमेव विद्यते। एकवर्णस्यापि न परिवर्तनं भवति सहस्रवर्षेषु। किमर्थम्? एषा अपौरुषेय भाषा। संस्कृतः सम्यक् रूपेण कृतः अतः इति संस्कृतः। सम्यक् रूपेण perfectly made knowledge is free from ambiguities अत्र लिखितम्। No modifications with time. परिवर्तनं न प्रयुज्यम्। अपि च संस्कृतभाषाया ज्ञानं सम्यक् रूपेण सूक्ष्म ज्ञानम् अपि सम्यक् रूपेण दातुं शक्यते। अन्यासु भाषासु एषा न शक्यते। केवल संस्कृतभाषायाम् एष सम्भवः। अतः अपौरुषेय ज्ञानम् अपौरुषेया भाषया दीयते। अतः संस्कृतभाषा अपौरुषेय ज्ञानस्य भण्डारः। अस्मिन् प्रौद्योगिकी ज्ञानम् अपि वर्तते। एतत् अपौरुषेय ज्ञानं सम्पूर्णरूपेण भारतवर्षे प्रकटितं भवति। अन्येषु देशेषु आंशिकरूपे कदाचित् भवति, प्राकट्यं भवति, किन्तु सम्पूर्णरूपे भारतवर्षे प्राकट्यं भवति। किमर्थं भारतवर्षे अन्यत्र किमर्थं न? एषः अन्यविषयः। एतस्य विषये अधुना न वक्तुं शक्नोमि समय अभावात्। कदाचित् सम्भवति चेत् तर्हि वदिष्यामि कदाचित्। अधुना एतद् विषये न वदामि। भारतवर्षे एतस्य ज्ञानस्य प्राकट्यं भवति। अपि च भारतदेशतः अन्यत्र सर्वत्र एतस्य ज्ञानस्य पुराकाले प्रचारः अभूत्। एन्साइक्लोपीडिया ब्रिटानिका एतस्मिन् पुस्तके किं लिखितमस्ति? आङ्ग्लेयभाषायामेव पठामि। Man must have an original cradle land whence the peopling of the earth was brought about by migration. As to man's cradle land, there have been many theories, but the weight of evidence is in favor of Indo-Malaysia. भारत, मलेशिया, साउथ ईस्ट एशिया एतत् क्षेत्रमेव अत्र कथ्यते। अपि च एकः जर्मन फिलोलॉजिस्ट एवं आर्कियोलॉजिस्ट आसीत् यस्य नाम फ्रीडरिश क्राइसर। स अवदत्, if there is a country on earth which can justly claim the honor of having been the cradle of the human race, or at least the seat of primitive civilization, the successive developments of which carried into all parts of the ancient world and even beyond, the country is assuredly India. Bharatavarsha. अपि च French philosopher Francois Voltaire किम् अवदत्? Everything has come down to us from the banks of the Ganges.
अत्र लिखितं न उपरि, this knowledge was spread out to the different parts of the world for the welfare of all. अपौरुषेयं ज्ञानम् ईश्वरात् आगत्य भारतवर्षे तस्य प्राकट्यम् अभवत्, अपि च एतत् ज्ञानं सम्पूर्ण विश्वे अगच्छत्, तस्य प्रचारम् अभवत् सर्वस्य हितार्थं। तस्य मुद्रा न नीयते, गृह्यते। अधुना ज्ञानस्य किं भवति? ज्ञानम् एकं पण्यवस्तुः अभवत्, एतस्य विपणिः भवति, किन्तु तदा ईदृशं न अभवत्। भारतीयज्ञानधारायां ज्ञानस्य विक्रयः न भवति, केवलं सर्वजनार्थहितार्थम् एतत् ज्ञानं दीयते सर्वेभ्यः। भारतीयशिक्षापद्धत्यां किं भवति? भौतिकज्ञानम् आध्यात्मिकज्ञानं च एक एव अस्ति। शिक्षा न केवलं पठनम्, अङ्कं प्राप्तिश्च, शिक्षा एका साधनारूपेण क्रियते। ये छात्राः सन्ति तेषां यादृशः संस्कारः, तत्संस्कार अनुसारेण एक शिक्षा शाखायाः ज्ञानं तस्य भितरि आगच्छति, तस्यां शाखायां सः पटुता लभ्यते। ईदृशं शिक्षा भवति। शिक्षा पद्धति ईदृशा आसीत् यत् ये शिष्याः आसन्, शिक्षा पद्धति द्वारा तेषां सम्पर्कः विभुचेतनतत्त्वम् ईश्वरं तेन सह भवति, अपि च ततः ईश्वरतः ज्ञानम् आगच्छति गुरोः माध्यमेन। ईदृशा शिक्षा पद्धतिः। भगवद्गीतायां पुनः वदामि, श्रीकृष्ण वदति, सर्वस्य चाहं हृदि सन्निविष्टः मत्तः स्मृतिर्ज्ञानम् अपोहनं च सर्वं ज्ञानम् ईश्वरतः एव आगच्छति। तत् सा धारा, सा ज्ञानधारा एव अपौरुषीय ज्ञानधारा शिक्षा पद्धत्या हृदि प्रस्फुटिता भवति। अपि च शिक्षा एक साधना रूपे क्रियते। भारतीय पद्धत्यां शिक्षा पूर्णरूपेण पुस्तकेषु न लेखितुं शक्यते। यत् पुस्तकं लिखिताः सन्ति, यत् लिखितं सन्ति तत् ज्ञानम् एक्स्प्लिसिट् नालेज् भवति। कोऽपि पठितुं शक्यते, पठित्वा ज्ञातुं शक्यते, तत् एक्स्प्लिसिट् नालेज्। किन्तु अन्य एका नालेज् अस्ति टैसिट् नालेज्, यत् लेखितुं न शक्यते। गुरोः सकाशे उपविश्य ततः यत् ज्ञानं गृह्यते तद् ज्ञानं हृदि स्फुरति। तद् ज्ञानं टैसिट् नालेज्, तत् पुस्तके न लभ्यते। पुस्तकात् पठित्वा एव ज्ञानं पूर्णरूपेण न अर्जनं कर्तुं शक्यते। अतः गुरोः अति आवश्यकम्। भौतिकज्ञानम् आध्यात्मिकज्ञानं द्वौ एव गुरोः प्राप्यते भारतीय शिक्षा पद्धत्याम्। एकं श्लोकमन्त्र अन्यत् अत्र लिखितमस्ति, तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानेनस्तत्त्वदर्शिनः। एषा शिक्षा पद्धतिः भारतवर्षस्य। गुरोः समीपं गत्वा ततः शिक्षां गृह्यते। अधुना अन्यविषयः। Examples of engineering achievements in ancient Bharat in the following areas: civil engineering and architecture. भिन्नाः क्षेत्राः सन्ति। प्रथमतः civil engineering and architecture. पश्यन्तु, पुरातनभारतवर्षे एतेषां मन्दिराणां निर्माणम् अभवत्। बहु पूर्वे 65 मीटर् उच्चतायुक्तं श्रीजगन्नाथमन्दिरम्, 66 मीटर् उच्चं श्री बृहदीश्वर मन्दिरं तञ्जौरे, 66 मीटर् उच्चतायुक्तम् अन्नमलाई मन्दिरं तिरुवन्नमलाई नगरे, 55 मीटर् उच्चं लिङ्गराजमन्दिरं भुवनेश्वरे। चिन्तयन्तु, वयं तु गच्छामः मन्दिरं,
दर्शनं कृत्वा आगच्छामः, किन्तु कति जनाः चिन्तयन्ति यत् तदा पुराकाले ईदृशं मन्दिरस्य निर्माणं कथं कृतवन्तः। अधुना चिन्तयन्तु 65 मीटर् अर्थात् 20 स्तरीय निर्माणं, 20 स्तरीय भवनम् अधुना यदि निर्माणं क्रियते यस्य जीवाधिकं वर्षं भवेत् तर्हि कीदृशं सिविल् इंजीनियरिंग् ज्ञानम् आवश्यकम्। अद्य अद्य यदि क्रियते कीदृशं ज्ञानम् आवश्यकम्, तत् ज्ञानं तदा वर्तते आसीत्। पश्यतु, सहस्राधिकम् वर्षाणि एतानि। अपि च एडवान्स्ड् इंजीनियरिंग इंस्ट्रूमेंट्स् एंड टेक्निक्स् एतस्य प्रमाणं पश्यन्तु। मदुरै नगरे एतानि गोपुराणि सन्ति। कति गोपुराणि? उच्चतायुक्त बहु उच्चतायुक्त गोपुराणि सन्ति। मध्ये गोपुराणां मध्ये नगरम् अस्ति। एकस्य गोपुरस्य स्थितिः अन्यानां सापेक्षं सामञ्जस्य वर्तते। कथम् एतस्य निर्माणं सम्भवम्, कीदृशा गणना आसीत्, यदा निर्माणं प्रारभ्यते तदा कुत्र प्रारभ्यते, कीदृशं क्रियते, बहु कैल्कुलेशन् आवश्यकं, बहु गणना आवश्यकं। तत् पुराकाले कृतवन्तः। अपि च पश्यन्तु अस्मिन् चित्रे 79 डिग्रीस् ईस्ट लॉन्जिट्यूड, एषा लॉन्जिट्यूड अस्ति। उत्तरे केदारनाथ मन्दिरं, दक्षिणे रामेश्वर मन्दिरम्। द्वयोः स्थितिः 79 डिग्रीस् ईस्ट लॉन्जिट्यूड मध्ये। अपि च अस्मिन् लॉन्जिट्यूड मध्ये 25 अन्यानि मन्दिराणि, कतिपय ज्योतिर्लिङ्गानि अपि सन्ति। किमर्थं? 79 डिग्रीस् ईस्ट लॉन्जिट्यूड तदा आर्यभट्ट यत् आसीत् तस्य मध्यरेखा आसीत्। कथं तत् कृतवन्तः, कथं कृतवन्तः? सहस्र किलोमीटर दूर यत् मन्दिरं स्थितं तस्य स्थितिः एक एव लॉन्जिट्यूड उपरि भवेत्। कथं कृतवन्तः? तिरुपति मन्दिरमपि अस्मिन्नेव अस्ति। अत्र पश्यन्तु, एलोरा मध्ये कैलासमन्दिरं, विशालमन्दिरम्। एतस्य निर्माणम् एकस्मात् एव प्रस्तरखण्डात् अभवत्। यदा प्रारभ्यते कथं कीदृशं कैल्कुलेशन् कृतवन्तः, कथं कृतवन्तः कैल्कुलेशन्, कुत्र स्तम्भः भवेत्, कुत्र बीम् भवेत्, यस्य भारं नेतुं शक्नोति न शक्नोति वा, सर्वगणना कृतवन्तः। कथं कृतवन्तः? अपि च अत्र पश्यन्तु, पुरी नगरे श्रीमन्दिरे, श्रीजगन्नाथमन्दिरे उपरि यत् सुदर्शनचक्रं वर्तते, सुदर्शनचक्रस्य क्लोजअप् अत्र। एतस्य भारं, गुरुत्वं प्रायशः 1 टन्, सम्भवतः अष्टधातुद्वारा निर्मितं, न जानामि सम्यक् रूपेण। तस्य आकारं विराट् आकारं। पश्यन्तु, जनत्रयम् अत्र सन्ति मन्दिरस्य शिखरे। एते प्रतिदिनं गच्छन्ति तत्र ध्वजारोहणं कर्तुं। जनत्रयः सन्ति, तेषां सापेक्षः अति विशालं सुदर्शनचक्रम्। एतस्य गुरुत्वं, भारं 1 टन्, 65 मीटर उपरि कथं तत् नीयते स्म, कथं तत् 1 टन् वस्तु नीयते स्म, कथं तत्र स्थापितं, चिन्तयन्तु। ईदृश बहु उदाहरणानि सन्ति भारतवर्षे, बहु उदाहरणानि। अत्र तु 4 एव दर्शयामि। अत्र पश्यन्तु, एकाम्बरेश्वरमन्दिरम्, 1,000 स्तम्भाः सन्ति, बहु विशालः मन्दिरः। कीदृशं सिविल् इंजीनियरिंग् ज्ञानम् आसीत्, कीदृशम् आर्किटेक्चर् ज्ञानम् आसीत्। एतत् चिन्नकेशवमन्दिरं कर्णाटकराज्ये,
एतस्य ख्यातः मन्दिरस्य ख्यातः तस्य चित्रं 3-dimensional architecture work, carving work, 3-dimensional. प्रकाशं न सम्यक् रूपेण अस्ति तत्र कथं ते दृष्टवन्तः, कथं शयन अवस्थायाम् उपरि कीदृशं कथं ते कुर्वन्तः न जानीमः. एतानि चित्राणि पश्यन्तु. बहु उदाहरणानि सन्ति. एतद् विशालमन्दिरम् इण्डोनेशिया मध्ये तत्र अस्ति. एकम् उदाहरणं ददामि. शास्त्रात् कलामूलशास्त्रम् एकं श्लोकं लिखितमस्ति यस्य अर्थम् इष्टिका ब्रिक्स् कीदृशा भवेत् तद्विषये ज्ञानमस्ति. ईदृशं बहुशास्त्रम् आसीत् अस्माकं देशे. परन्तु these bricks are in 4, 5, 6 and 8 unit widths and twice that in length. The depth in the middle and in the two ends is 1/4 or 1/3 the width. Again, these bricks should be normally dried and baked. एकः एव श्लोकः अस्मात् पुस्तकात्. तस्मिन् कथम् इष्टिका निर्माणं क्रियते तस्य विवरणमस्ति. तेषाम् इष्टिका विषये अत्र डिक् टेरेसी लिखितवान्. तस्मिन् ग्रन्थे लास्ट् डिस्कवरीस् एकं पुस्तकं लिखितं तेन. तस्मिन् सः लिखति, the Vedic Indians built bricks that could last not years but thousands of years. The British dug up Harappa for its bricks, which they used as ballast on the rail bed. आङ्ग्लजनाः रेल यदा क्रियते कुर्वन्ति स्म भारतवर्षे, हडप्पातः खननं कृत्वा उत्खननं कृत्वा इष्टिका प्राप्य तत् रेल्वे कन्स्ट्रक्षन् प्रयोगं कृतवन्तः. Harappan bricks contain no straw or mining material and are still in usable shape after 5,000 years. यह विषयः. शिप बिल्डिंग, पोत निर्माण, पोत भवति न शिप. Advanced knowledge of shipbuilding and navigation existed in ancient India. Indian traders traveled on large ships to different parts of the world. एतद् विषये चित्राणि तु न सन्ति, किन्तु किञ्चित् लिखितम् अस्ति. 15 शताब्दीय यूरोपियन् पर्यटकः निकोलो काण्टी भारतवर्षम् आगत्य स दृष्टवान् तदा भारतवर्षे कीदृशं पोतमस्ति, यूरोपे च कीदृशम् अस्ति. स लिखितवान्, the Indian ships are much bigger than our ships. Their bases are made of boards in such a way that they can face formidable storms. Some ships are made in such a way that if one part becomes useless, the rest of the parts can do the work. चिन्तयन्तु. बोधस्य एकः अङ्गः क्षतिग्रस्तः तथापि अन्यानि अङ्गानि कार्यं कुर्वन्ति. कीदृशं डिज़ैन् अस्ति. अन्यश्च लेफ्टिनेण्ट् वाकर् 1811 वर्षे लिखितवान्, the ships in the British fleet had to be replaced every 12th year, but the Indian ships made of teak would function for more than 50 years without any repair. अन्यत्र अहं पठितवान्, अत्र न दर्शयामि, पठितवान् अहं यत् ईस्ट इंडिया कंपनी सकाशे एकं पोतम् आसीत् यः 80 वर्षाः कार्यं कृतवान्. नो रिपेयर, संशोधनं न आवश्यकम्. 80 वर्षाः, 80 years the ship worked, East India Company ship made in India. अपि च Walter Salvage, French traveler, in the book La Hindu, Sir Kim likhati, Hindus were in the forefront in the art of shipbuilding, and even today they can teach a lesson or two to the Europeans. The British, who are very apt at learning the arts, learned a lot of things about shipbuilding from the Hindus. एषः कः जानाति कोऽपि? एषः वास्को ड गामा. यदा यूरोप् प्रान्ते पोतनिर्माणं ते कृतवन्तः, बृहत् पोतं, ते चिन्तितवन्तः यत् अधुना भारतवर्षं गमिष्यामः. भारत
भारतं गन्तुं जलमार्गं वयम् अन्वेषणं कुर्मः। तदा कोलम्बस् गतवान्, स तु सर्वे जानन्ति, स तु अमेरिका गतवान्, वास्को ड गामा भारतम् आगतवान्, लिस्बन्तः स प्रारभ्य भारतम् आगतवान्। तेन चिन्तितं यत् मम पोतं, बृहत् पोतं, यूरोपस्य विशालपोतः तस्य समीपे आसीत्। सः कथम् आगतः भारतं? लिस्बन्तः आगत्य अत्र केप ऑफ गुड होप, अपि च अत्र आगत्य सः भारतीय वणिका सह मिलितवान्। स भारतीय वणिका तदा तं भारतस्य मार्गं दर्शयति स्म। तेन साहाय्येन स भारतम् आगन्तुं शक्नोति स्म। तदा वास्को ड गामा लिखति स्म यत् यदा स भारतीय पोतं दृष्टवान् आसीत्, विस्मय आश्चर्यचकितो भूतः। भारतीयानां पोतः 10 गुणम् अधिकं विशालम् आसीत्। Vasco da Gama himself writes in his logbook that Indian ships were 10 times larger than European ships. एतत् चेत् क्रिस्टोफर कोलंबस शिप, एतत् वास्को ड गामा शिप, भारतीय पोताः ईदृशाः बहु विशालाः। शिप बिल्डिंग इंडस्ट्री पुराकालतः एव अस्ति। अधुना मशीनिंग ऑफ हेवी ऑब्जेक्ट्स जनसाधारणं न बोधितुं शक्नुवन्ति। ये मशीनिंग प्रोसेस जानन्ति ते सम्यक् रूपेण बोधितुं शक्नुवन्ति। अहं किं वदामि, अत्र 2 उदाहरणे, होय्सलेश्वर मन्दिरं हासनमध्ये कर्णाटके, अपि च चन्नकेशव मन्दिर बेलूरु मध्ये कर्णाटके। अस्मिन् प्रदेशे ईदृशानि मन्दिराणि सन्ति, ईदृशाः स्तम्भाः तेषु मन्दिरेषु। एकस्य स्तम्भस्य क्लोजअप अत्र दृश्यते। पश्यतु, स्तम्भस्य आकारः पश्यतु। कथम् एतत् आकारं निर्मीयते, कथं प्राप्तुं शक्यते? स्पष्टरूपेण एतत् दृश्यते यत् एतत् आकारं मशीनिंग द्वारा प्राप्तं। मशीनिंग, लेथ मशीन ये जानन्ति ते बोधितुं शक्नुवन्ति। लेथ मशीन मध्ये टर्निंग ऑपरेशन भवति। टर्निंग ऑपरेशन द्वारा ही एतत् कर्तुं शक्यते। हस्तेन छेनी हथौड़ी द्वारा एतत् न कर्तुं शक्यते। या रेखाः सन्ति ताः सर्वाः स्पष्टरूपेण दर्शयन्ति यत् एतत् मशीनिंग द्वारा कृतम्। लेथ मशीन किं भवति? अत्र एकम् आधुनिक लेथ मशीनं दर्शयामि। पश्यन्तु, अत्र एकं स्टील पीस मशीनिंग क्रियते। ईदृशम् आकारम् अस्य, ईदृशम् आकारं लेथ मशीन द्वारा ही क्रियते। अपि च चिन्तयन्तु, एतत् प्रस्तरखण्डम्, एतस्य भारं भविष्यति 1 टन 2 टन न जानामि। एतस्य मशीनिंग तदा पुराकाले कथं क्रियते? अद्य आधुनिककाले आधुनिकयन्त्रेण, विद्युत् चालित लेथ यन्त्रेण अपि एतत् कर्तुं न शक्यते। अति दुष्करः एषः, अति दुष्करः। ये जानन्ति लेथ विषये ते जानन्ति, बोधितुं शक्नुवन्ति। अति दुष्करः अद्यापि आधुनिककाले। तदा बहुवर्षपूर्वे, प्रायशः 1000 वर्षपूर्वे लेथ मशीन कीदृशम् आसीत् निश्चयेन, अथवा कथम् एतत् गृह्यते? लेथ मशीन द्वारा एतत् क्रियते स्म। एकः ग्रन्थः आसीत्, यन्त्रार्णवः। यन्त्र अर्णवः, अर्णवः अर्थात् सागर, यन्त्राणां सागरः। अस्मिन् ग्रन्थे यन्त्रविषये बहु लिखितमस्ति। एकः श्लोकः अत्र अस्ति यत्र यन्त्रस्य परिभाषा दीयते। The generation of energy or motion through the continuous movement or rotation of shafts, wheels or teeth as in gears is called a machine. अत्र definition machine अस्मिन् श्लोके। अधुना आधुनिक समय अहं मेकानिकल इंजीनियरिंग पठितवान्। मेकानिकल इंजीनियरिंग ये पठन्ति मशीनस्य परिभाषा एषा एव परिभाषा अद्यापि।
तत् लिखितं बहु पूर्वे अस्मिन् ग्रन्थे यन्त्रार्णवः यन्त्राणाम् अर्णवः द ओशन् आफ् मशीन्स् अधुना मेटलर्जी कतिपय उदाहरणानि सन्ति Ancient Northwest India is the earliest known civilization that produced zinc on an industrial scale. Craddock and others 1983 मध्ये शोधं कृत्वा एतत् प्रकाशितं कृतवान्. There is evidence of copper technology in 3000 BC in the Himalayan region. 3000 BC. अद्यतः 5000 वर्षपूर्वे यदा कलियुग प्रारभ्यते, यदा श्रीकृष्ण आसीत्, यदा श्रीकृष्णः निजधामं गतः तदा कलियुगः प्रारभ्यते. तत्समये हिमालयन रीजन मध्ये कॉपर टेक्नोलॉजी आसीत्. पी अग्रवाल शोधं कृत्वा एतस्य प्रकाशनं कृतवान्. India taught brass and zinc metallurgy to the world. Distillation techniques for smelting zinc, which the Indians used for centuries, was patented by William Champion in 18th century Britain. Zinc, एतस्य स्मेल्टिंग बहु दुष्करः. किमर्थम्? यदा तस्य तरलं रूपं प्राप्यते तत्पश्चात् यदा स्मेल्टिंग क्रियते बहु शीघ्रं तस्य बाष्पीकरणं भवति. अतः शुद्धं जिङ्कं प्राप्तिः अति दुष्करकार्यम्. अतिशीघ्रं तस्य बाष्पीकरणं भवति. केवलं भारतवर्षे तत् टेक्निक् आसीत्, सा प्रक्रिया आसीत् येन जिङ्क् प्राप्तुं शक्यते. जिङ्क् एण्ड् ब्रास् मेटलर्जी एतस्य ज्ञानं भारततः विश्वं गतवान्. ए.के. बिस्वास् एषः अरुण कुमार बिस्वास् एषः IIT कानपुरे प्रोफेसर् आसीत्. मेटलर्जी मम शिक्षकः आसीत् एषः. अहं तत्र एव पठितवान् बीटेक्. अहं तु मेकानिकल् ब्राञ्च् कृतवान्, एषः मेटलर्जी ब्राञ्च् आसीत्. अधुना तु सः रिटैर् कृतवान्. अहं जानामि बहु शोधं कृतवान् एषः, बहु शोधं भारतीय मेटलर्जी पद्धत्यां बहु शोधं कृतवान्. The deepest gold mines of the ancient world were found in the Musty region in Karnataka. Great expertise was developed in ancient India in production of metal goods. Wensang in the 6th century writes about the manufacturing process of Buddha images of copper and bronze that each stage of the manufacturing process is handled by a specialist. बहुपटुः आसीत्. पाठव्य आसीत्. एको जनः एक प्रोसेस् एव क्रियते स्म. अत्र पश्यन्तु. Considered one of the most remarkable feats in metallurgy, the seamless celestial globe. Celestial globe किं भवति? एतस्य चित्रमत्र दीयते. Celestial globe, a spherical device that shows the apparent positions of the stars in the sky, was first made in medieval India. Till the 1980s, Western metallurgists believed that it is technically impossible to produce metal globes without any seams, even with modern technology. 1980 मध्ये तदा आधुनिक मेटलर्जिस्ट् गणाः एतत् कर्तुं शक्यते, एतत् कुर्वन्ति स्म. भारतवर्षे medieval period एतत् क्रियते स्म. According to Arthashastra of Kautilya, a kingdom must have a director of metals who should establish metal factories and a director of mines who should inspect mines. अर्थात् मेटलर्जी माइन्स् एतत् बहु उन्नत आसीत्. राज्यमध्ये एकः निदेशकः आसीत्, मेटल्स् निदेशकः एकः निदेशकः आसीत्, माइन्स् निदेशकः ईदृशम्. पुनः कतिपय श्लोकाः सन्ति. बृहत् विमानशास्त्रम् इतः. Having stated about the tortoise furnace as per the scientific treatise, now let us study the shape and size for further understanding. Furnace विषये ज्ञानमस्ति. अपि च एकं, for melting all types of metal there are 532 types of air blowers. एतत् दीयते शास्त्रेषु. अत्र एकं वाक्यं मुहम्मद वजीरुद्दीन एषः प्रकाशितवान् जर्नल ऑफ वर्ल्ड इंस्टीट्यूट फॉर एशियन स्टडीज. किं लिखितं तेन? Before the advent of high pressure technology, zinc had to be produced as a vapor because of vast difficulties in its distillation process. But it was distilled in India more than 2000 years earlier
to the use of highly sophisticated pyrotechnology. चिन्तयन्तु, स्टील् मेटलर्जि and nanotechnology. Nanotechnology श्रुत्वा जनाः वदन्ति, वास्तविकरूपेण nanotechnology आसीत् वा पुरा भारतवर्षे पुराकाले? वयं पश्यामः. Ancient Indians had developed the highly sophisticated steel technology. Indian steel was called Hindwani or wood steel. The use of high carbon alloys was not known in Europe previously, and thus the research into woods or Indian steel played an important role in the development of modern English, French, and Russian metallurgy. Cyril Stanley Smith in History of Metallurgy. Bharatiya steel bahumulyam आसीत् विदेशे. एतत्तु सर्वे जानन्ति एव. आर्यन् पिलर् इन् मेहरौली. आयासमलं न वर्तते. रस्टिङ्ग्. आयासमलं कथ्यते रस्टिङ्ग्. Swords made of Indian steel were highly prized all over the world for their sharpness, toughness, and ease of bending without any fracture. They were called Damascus swords, since the Europeans used to get them from Damascus sword makers who got the steel ingots from India. भारततः स्टील् इङ्गट् प्राप्य डेमस्कस् मध्ये सिरिया मध्ये ते अस्य निर्माणम् अकुर्वन्. तदा तत्र निर्यातम् अकुर्वन् यूरोपे. ड्यूरण्ट् लिखति, the tempering of steel was brought in ancient India to a perfection unknown in Europe till our own times. King Porus is said to have selected as a specially valuable gift for Alexander not gold or silver but 30 pounds of steel. गुरु राजा अलेक्जेंडराय दत्तवान्. वयं तु जानीमः अलेक्जेंडरस्य कथा. अलेक्जेंडर् पुरु तयोः युद्धम् अभवत्. पुरुः पराजितः अभवत्, स बन्दी अभवत्. स गतवान् अलेक्जेंडरस्य समीपे. अलेक्जेंडर् पृच्छति स्म, कीदृशम् आचरणं करणीयं प्रयासः. स उक्तवान्, यथा एको राजा अन्यं राजानं प्रति करोति तादृशम् आचरणं करोतु. एतत् श्रुत्वा अलेक्जेंडर् बहु प्रभावितः. ततस्तं मुञ्चयति स्म. तत्पश्चात् कुरु राजा अलेक्जेंडराय उपहारं दत्तवान्. किम् उपहारं? स्टील्. भारतीय ध्वनिः नागच्छति महोदय. ध्वनिः नागच्छति महोदय. हरि ओं महोदयः, इदानीं ध्वनिः न आयाति. हलो, मम वाणी श्रूयते? नमो नमः महोदयः, अहं श्रूयते इदानीं. आमां श्रूयते. नमस्कार. जपेश महोदयस्य वाणी तु न श्रूयते स्म, अत एव वयं प्रारम्भं कुर्मः. हलो, प्रोफेसर् गंगाधर आगतः अस्ति. पप्पू कुमारः. आं महोदय, कुर्मः महोदय. प्रोफेसर् गंगाधर पण्डा महोदय आगतः. तस्य आरम्भः भवेत्. अस्तु अस्तु महोदय. आम्, इदानीम् अस्माकं मध्ये मुख्यातिथयः महोदयाः आगतवन्तः सन्ति. तेषां परिचयं वयं कृतवन्तः स्मः. ते महोदयाः सन्ति सम्माननीयाः, श्रद्धेयाः, सम्पूज्याः श्रीमन्तः प्रोफेसर् गंगाधर पण्डा महोदयाः. एतेषां विषये वयं यत् परिचयं कृतवन्तः, किञ्चित् अहं महोदय यदा अहं जानामि तदा
न आसन्, अतः इदानीम् अहं कारयितुं पुनः इच्छामि, अतः करोमि इदानीम्। एते महोदयाः सम्प्रति अत्रैव झार्खण्डे कोल्हान विश्वविद्यालये कुल कुलपतिपदम् अलङ्कुर्वन्तः सन्ति। इतः पूर्वम् एते महोदयाः वाराणस्यां सम्पूर्णानन्दसंस्कृतविश्वविद्यालये पुराणे इतिहासविभागे अध्यक्षपदम् अलङ्कुर्वन्तः आसन्। पुनः एते महोदयाः अत्र झारखण्डे कोल्हान विश्वविद्यालये द्वितीयं वारं कुलपतिपदम् अलङ्कुर्वन्तः सन्ति। इतः पूर्वम् एते महोदयाः श्रीजगन्नाथसंस्कृतविश्वविद्यालयः श्रीविहारः पुरी उड़ीसायां कुलपतयः आसन्। पुनः एते महोदयाः भारते विश्वे च संस्कृतक्षेत्रे मूर्धन्यविद्वांसः सन्ति। भारतसर्वकारस्य शिक्षामन्त्रालये अपि एते महोदयाः संस्कृतस्य शिक्षा परामर्शदातारः अपि आसन् पूर्वम्। इदानीम् एते महोदयाः अस्माकं मध्ये उपस्थिताः सन्ति। अस्माकं सौभाग्यम् अस्ति यत् एतेषां महोदयानाम् वयं व्याख्यानं शृणुमः। इदानीम् एतेषां महोदयानाम् अत्र अस्मिन् कार्यक्रमे यः विषयः अस्ति स विषयः अस्ति एकविंशतिशताब्द्यां संस्कृतभाषायाः महत्त्वम्। एकविंशतिशताब्द्यां संस्कृतभाषायाः महत्त्वम्। इदानीम् अहम् एतान् महोदयान् स्वागतं कृत्वा एतस्मिन् विषये व्याख्यानस्य कृते अहं महोदयान् सादरं प्रार्थयामि, निवेदयामि। महोदयाः। मम ध्वनि श्रूयते सर्वेभ्यः? आं महोदय, श्रूयते। आमिति कथयन्तु। कंठे यस्य विराजते हि गरलं शीर्षे च मन्दाकिनी वामाङ्गे गिरिजाननं कटितटे शार्दूलचर्माम्बरम् माया यस्य रुणद्धि विश्वमखिलं तस्मै नमः शम्भवे जम्बुवज्जलबिन्दुवज्जलजवज्जम्भालवज्जालवत् परमा सम्माननीयः राष्ट्रपति सम्मानेन सम्मानभाजः अस्माकम् अग्रजः झारखण्ड प्रान्तस्य संस्कृतभारत्याः अध्यक्षः प्रोफेसर चन्द्रकान्त शुक्ल महोदय इदानीं यवनिकायां दृश्यमाना सन्ति। अस्माकं कोल्हान विश्वविद्यालयस्य संस्कृत विभागस्य अध्यक्षः तपेश्वर पांडे महोदय, पूर्ववक्तारः चक्रवर्ती महोदय, अन्ये सर्वे विद्वांसः सर्वा विदुषश्च। वस्तुतः संस्कृत दिवसस्य उपलक्ष्ये इदानीं सप्ताहव्यापी कार्यक्रमः भवति। यतोहि भारत सर्वकारस्य अयं निर्देशः भवति। संस्कृत दिवस कथं श्रावणी पूर्णिमायां परिपाल्यते तत्र कश्चन विशेष परंपरा वर्तते, वैदिकं रहस्यं च वर्तते। वैदिकं रहस्यम् इदं यत् अस्मिन् दिने उपाकर्म भवति। उपाकर्म एकं वैदिकं कर्म भवति। तस्मिन् दिने स्वस्व परंपरायां स्वस्व शाखायां दीक्षितः आचार्यः स्वस्व शिष्यान् नीत्वा नदीतटम् उत यत्र नदी नास्ति तत्र पुष्करिणी तटं गत्वा कार्यत्रयम् आचार्यः विदधति। प्रथमं भवति प्रायश्चित कार्यक्रम। गतवर्षेषु नाम पूर्व उपाकर्म दिनात् आरभ्य अस्य वर्षस्य उपाकर्म दिनं यावत् यानि यानि ज्ञातानि अज्ञातानि च पापानि आचरितानि तेषां पापानां प्रायश्चितं भवति। ततः परं
केचन संस्काराः पाल्यन्ते, नूतन यज्ञोपवीतस्य धारणं भवति, ऋषिपूजनं भवति, अपामार्गद्वारा स्नानं भवति, सर्वं तावत् तद् पूजा विधानं कृत्वा ततः परं वेदशाखायां स्वस्वशाखायां शिष्यग्रहणं कुर्वन्ति। यतो हि भवन्तः जानन्ति किल अस्माकं वेदानां चतुर्णां वेदानां बहवः शाखाः आसन्। इदानीं दौर्भाग्यात् कालवशात् बहवः शाखाः विलुप्ताः सन्ति। इदानीं भारतसर्वकारद्वारा किमपि संस्थानं निर्मितं वर्तते, तद् भवति महर्षि सान्दीपनि वेदविद्या प्रतिष्ठानं। तेन संस्थानेन वैदिक कार्यस्य वेदविज्ञानस्य उद्धारार्थं नैके कार्यक्रमाः अनेन संस्थानेन विधीयन्ते। तेषु कार्यक्रमेषु एकः कार्यक्रमः भवति वैदिक परम्परया रक्षणं, पुनश्च शाखाया शाखानां पुनरुद्धारणं। तत्र मम कथनस्य तात्पर्यं भवति अस्मिन् दिने उपाकर्म भवति, अतएव वेदस्य रक्षार्थं सर्वे दृढपरिकराः भवन्ति। तस्मात् इदं दिनं संस्कृतस्य कृते उत्तमं दिनं भवति इति भारतसर्वकारेण अयं दिवसः संस्कृतदिवसरूपेण परिपाल्यते। औ परिपालयन् इदानीमपि परिपालयन्तः वयं पालनं अस्य सर्वं तावत् महता उत्साहेन कार्यक्रमान् वयम् आयोजयामः। परन्तु अयं कार्यक्रमः भारतसर्वकारे प्रथमनाम श्रावणी पूर्णिमायां भवति। परन्तु कदाचित् सर्वे तस्मिन् समये अपि राष्ट्रीय कार्यक्रमः भवति, ध्वजारोपणं भवति। कदाचित् तस्मिन् समये संस्थासु अवकाशः वर्तन्ते। अतएव सर्वकारेण उक्तं यत् अयं कार्यक्रमः सप्ताहव्यापी स्यात्। अतएव विभिन्नेषु विद्यामन्दिरेषु अन्य संस्थासु च अयं कार्यक्रमः सप्ताहव्यापी कार्यक्रमः चलति। तदवसरे अयं कार्यक्रमः अपि अस्माकं झारखण्डप्रान्तस्य संस्कृतभारतीद्वारा परिचाल्यते इति महतः प्रमोदस्य विषयः। अस्य पर्वणः कापि पौराणिकी कथा वर्तते। यथा वामनावतारे यथा बलिं वसुधां याचयामास, ततः परम् एकं पदः भगवतः एकं पादः बले शिरसि स्थापितः। तं तावत् सुलोकनामकं पातालं तं प्रेषयामास, यत्र प्रह्लाद तस्य पितामहः पूर्वतया वर्तते। बलिं यदा प्रेषयामास तर्हि बलि महान् भक्तः आसीत्। भक्तस्य अधीनः भगवान् भवति। तर्हि भक्तस्य अनुरोधं स्वीकृत्य भगवान् अपि तेन साकं सुलोकलोकं गतः। तो हि बलि याचयामास यत् सुतललोकं, तत्र सप्तपातालाः भवन्ति, यस्मिन् पाताले तिष्ठति प्रह्लाद तद्भवति सुतललोकं भगवान्। यतो हि सदैव भगवान् तस्य सम्मुखे स्यादिति तस्य प्रार्थना। भगवान् तस्य प्रार्थनाम् अङ्गीकृत्य तत्र गतवान्। वैकुण्ठलोकः शून्यतां गतः। अतएव लक्ष्मी नारदस्य परामर्शं स्वीकृत्य नारीवेषं धृत्वा, सामान्य नारीवेषं धृत्वा अस्य बलेः मणिबन्धे राक्षीं वा रक्षासूत्रं बन्धनं कृत्वा उपहाररूपेण विष्णुं याचयामास। पुनश्च विष्णुम् आनीतवती। तस्मात् तद्दिनात् एतदपि पौराणिकरीत्या अपि अस्य दिनस्य भवति। भगिनी भ्रातुः हस्ते तत्र रक्षाबन्धनं कृत्वा तस्य समस्तं सौख्यं निरामयं जीवनं वाञ्छति, कामयति। तर्हि तज्जत् पत्रं भवति। अस्माकं प्रान्ते किं भवति, ये पुरोहिताः भवन्ति, यजमानस्य गृहं गत्वा
तदेव पौराणिकं मन्त्रं पठन् आशीषं प्रयच्छति येन वद्धो बलिराजा दानवेन्द्र महाबलः तेन त्वां प्रतिवदनामि रक्षे माचल माचल नाम येन यन् नाम येन सूत्रेण बलिराजा लक्ष्म्याः बद्धः हे सूत्र तेन सूत्रेण त्वां नाम यजमानं प्रतिवदनामि हे सूत्र यजमानं कृत्वा माचल माचल सर्वत्र तस्य रक्षा कृता। अन्य अपि परंपरा वर्तते इंद्र प्रसंगेन वर्तते परन्तु विस्तारविषयति विस्तारतया तस्य इदानीं भाषणं प्रवचनं भवतां निकटे न क्रियते। तर्हि इदानीं यः प्रसङ्गः वर्तते अस्मिन् प्रसङ्गे इदानीं एकविंशतिशताब्द्यां कथं संस्कृतस्य भूमिका भविष्यति इदानीं पुनरावलोकनं वयं कुर्मः। पूर्वतया अस्माभिः किं कृतम् इदानीं नाम गतः इदानीम् एकविंशतितमे वर्षे नाम 2020 वर्षः गत 2020 वर्षाणि अस्माभिः व्यतीतानि। अस्मिन् वर्षे किं वयं कुर्मः किं च कृतं किं च अवशिष्टं वर्तते इदानीं पुनरावलोकनस्य स्वस्य अध्ययनस्य आत्मसमीक्षायाः अवसरः वर्तते। तत्तु भवतां निकटे उच्यते यतो शिक्षा तु शिक्षानीतिद्वारा एव परिप्रकाशिता भवति। स्वाधीनतायाः परं स्वाधीनभारतं यदा जातं तत्र भवति 1947 भवति। ततः परं प्रथमतया शिक्षायाः कृते आयोग गठितः उच्चशिक्षायाः कृते तद्भवति हायर एजुकेशन कमीशन। तस्य अध्यक्ष आसीत् राधाकृष्णन् महोदय। राधाकृष्णन् महोदयानां मुख्यं यद् ध्येयमासीत् तद् एम्स् एण्ड् ऑब्जेक्टिव्स् यद् वर्तते तद्भवति उच्चशिक्षायाः कथं विस्तारः भवति। उच्चशिक्षायाः विस्तारेण तत्र आयोगस्य संस्कृतिद्वारा विश्वविद्यालय अनुदान आयोग अथवा यूनिवर्सिटी ग्रांट्स कमीशन संजातः। तद्द्वारा इदानीम् अवलोकयन्तु संस्कृतस्य विकासः संजातः। इदानीं विश्वविद्यालय अनुदान आयोगद्वारा भारतवर्षे इदानीं 18 संस्कृत विश्वविद्यालयाः सन्ति। इदानीम् अस्माकं महान् हर्ष प्रकर्ष यद् गतवर्षे अस्माकं सर्वकारेण यत् मानित विश्वविद्यालय त्रयः आसन् तेषां केन्द्रीय विश्वविद्यालयत्वेन नामान्तरं कृतवान् सर्वकारः। तर्हि इदानीं राष्ट्रीय संस्कृत संस्थानं केन्द्रीय विश्वविद्यालय संजात राष्ट्रीय लाल बहादुर शास्त्री संस्कृत विद्यापीठं तिरुपति संस्कृत विद्यापीठम् इति अस्माकं किं भवति उपलब्धिर्वर्तते। अतएव किं भवति क्रमशः नाम हायर एजुकेशन भवति राधाकृष्णन् कमीशन भवति विश्वविद्यालय अनुदान आयोगस्य संस्कृतिद्वारा भारत सर्वकार एवं तावत् संस्कृतस्य कृते कृतवान्। ततः परम् अपर कश्चन आयोग संजातः। तस्य आयोगस्य नाम भवति मुदालियर कमीशन लक्ष्मणस्वामी मुदालियर इति। तेषाम् अधीने केवलं माध्यमिक शिक्षायाः कथं परिप्रकाशः स्यात् तस्य विकासः स्यात् तत्र भवति। परन्तु तत्र तु केवलं माध्यमिक शिक्षायाः परिसरः आसीत्। संस्कृतस्य विषये तु अनेकाः तत्र संस्कृतयः वर्तन्ते परन्तु तथा तस्य समीक्षणस्य इदानीम् अवसरः नास्ति। परन्तु ततः परं 1964 मध्ये ततः पूर्वम् एतत् मध्ये संस्कृत आयोगस्य सुनील कुमार चटर्जी महोदयेन अध्यक्षेण 1955 मध्ये संस्कृत आयोगस्य संगठनं जातम्। संस्कृत आयोगः न केवलं दिल्ल्याम् उपविश्य भारतस्य प्रतिखण्डं प्रतिप्रान्तं गत्वा भ्रामं संस्कृत विद्वद्भिः साकं मिलित्वा संस्कृत संस्थाभिः साकं मिलित्वा संस्कृतस्य पुस्तकालयं गत्वा भारते संस्कृतस्य का स्थितिः वर्तते तस्य सर्वेक्षणं कृत्वा ततः परं संस्कृतिं दत्तवान् इयं समितिः दत्तवती। तत्र संस्कृतिद्वारा राष्ट्रीय संस्कृत संस्थानस्य तत्र
निर्माणं जातं राष्ट्रीय संस्कृत संस्थानस्य अधीने तदानीं पञ्च एव परिसराः आसन् इदानीं तत्र 12 मुख्यालयं संकलय्य इदानीं 13 परिसराः वर्तन्ते संस्कृत कथं वर्धिष्णुं वर्तते भवन्तः जानन्तु इदानीं तु विश्वविद्यालयः ततः परं संस्कृतिद्वारा आदर्श संस्कृत महाविद्यालयस्य शोधसंस्थानस्य स्थापना संजाता तत्र किं तत्र आसीत् प्रतिराज्यं न्यूनातिन्यूनम् एकः आदर्श महाविद्यालयः स्यात् इदानीं मन्ये 28 आदर्श महाविद्यालय और शोधसंस्थानानि चत्वारि सन्ति ते तत्र स्वस्वप्रान्तेषु विश्वविद्यालयेन साकं सम्बन्धाः वर्तन्ते केचन राष्ट्रीय संस्कृत विश्वविद्यालय दिल्ली द्वारा एव सम्बद्धाः वर्तन्ते तेषामपि उद्देश्यं भवति संस्कृते प्रसिद्धतारवसानं तत्र अपि कानिचन शोधसंस्थानानि वर्तन्ते यथा कुपुस्वामी शास्त्री रिसर्च इन्स्टिट्यूट् वैदिक संशोधन मण्डलम् इदानीं पूर्णप्रज्ञा विद्यापीठ स्व सम्प्रदायस्य यथा पूर्णप्रज्ञा विद्यापीठ भवति तत्तु तस्य इदं संस्थानं मया तत्र परिलक्षितं तत्र तु द्वैतपरम्परायां यावत्यः पाण्डुलिपयः आसन् प्रायः तासां पाण्डुलिपीनां प्रकाशनं सञ्जातम् एवं च कुपुस्वामी संस्थानं भवतु अडियार् लैब्ररी भवतु अनेकानि तत्र संस्थानानि वर्तन्ते संस्कृतस्य कार्यं भवति यदा अटल बिहारी वाजपेयी महोदय तत्र अस्माकं माननीयः प्रधानमन्त्रिणः आसन् तेषां निर्देशेन राष्ट्रीय पाण्डुलिपि मिशन फॉर मैन्युस्क्रिप्ट्स इति संस्थानं जातं तत्र अपि बहवः शाखा विभिन्नासु प्रान्तेषु वर्तन्ते विश्वविद्यालयेषु मैन्युस्क्रिप्ट रिसर्च सेंटर मैन्युस्क्रिप्ट कंजर्वेशन सेंटर इति बहवः संस्थाः वर्तन्ते अतएव पाण्डुलिपीनां यथा क्षयः भवति लोपः भवति संग्रहः जातः लक्षाधिकाः पाण्डुलिपयः इदानीं संरक्षिताः वर्तन्ते तेषां कंजर्वेशन संरक्षणम् अपि सञ्जातम् एवं प्रकारेण इयं संस्था अपि कार्यं करोति ततः परं 1964 मध्ये कोठारी कमीशन दौलत सिंह कोठारी महोदयेन आधिक्येन कमीशन जातं तस्मिन् समये महती चर्चा आसीत् संस्कृतस्य विषये यतोहि 3 लैंग्वेज पॉलिसी तत्र तस्मिन् एव कोठारी आयोगस्य मध्ये वर्तते तत्र चर्चा आसीत् यः खलु तत्र संस्कृत यदा इदानीं चर्चा भवति कि नूतन शिक्षानीति 2020 मध्ये संस्कृतस्य किं स्थानं भवति इदानीं चर्चा सत्र भवति तस्मिन् समये 1966 मध्ये आयोगस्य संस्कृतयः समागता तस्य तासु संस्कृतिषु संस्कृतस्य किं स्थानं भवति केचन कथयन्ति संस्कृतस्य तस्मिन् समये सम्यक्तया स्थानं नास्ति किमर्थं स्थानं नास्ति यतोहि 3 लैंग्वेज फॉर्मुला त्रिभाषी सूत्रानुसारेण प्रथमं भवति मातृभाषा द्वारा शिक्षणम् उत राज्यभाषा द्वारा शिक्षणम् ततः परं द्वितीय स्थाने स तु अन्यां भाषां नेष्यति तत्र आङ्ग्लभाषां भवतु हिंदी भाषा भवतु तृतीय स्थाने विदेशी भाषा ग्रीक भवतु लैटिन भवतु अतः यदि ऐच्छिकरूपेण सेकेंड लैंग्वेज द्वितीय सूत्रे संस्कृतम् अथवा तृतीय स्थाने संस्कृतं नेष्यति इदानीमपि यदि सर्वेक्षणम् अशेषेषु राष्ट्रेषु अस्माभिः क्रियते तर्हि अवलोक्यते अक्षीलक्षीकृतं कर्तुम् अस्माभिः शक्यते इदानीं बहुषु प्रान्तेषु माध्यमिकस्तरे अपि संस्कृतं नास्ति उदाहरणपूर्वकं तमिळुनाडु राज्यं वर्तते तत्रापि हाईस्कूल मध्ये माध्यमिकशिक्षासु संस्कृतं नास्ति महाराष्ट्र प्रान्ते प्रायः नास्ति एवमपि अस्यामपि इदानीमपि शिक्षानीति प्रसरणे यदि चर्चा क्रियते अनेकेषु प्रान्तेषु राज्येषु संस्कृतं न पठ्यते कुत्रचित् भवति 50-50 वर्तते यथा उत्कल प्रान्ते 50 संस्कृतं भवति 50 हिंदी भवति इदानीमपि 50 संस्कृतं भवति
50 स्किल डेवलपमेंट भवति संस्कृतस्य कृते माध्यमविस्तरे यत् स्थानं प्राप्तव्यम् आसीत् इदानीं तत् स्थानं न लभ्यते चर्चा जाता। ततः परं न्यू एजुकेशन पॉलिसी 1986 आगतं तत्रापि संस्कृतस्य विषये चर्चा जाता तथा न भवति। ततः परं 92 मध्ये रामास्वामी आयोगस्य तत्र केवलं 96 शिक्षानीति आसीत् एनईपी आसीत् नेशनल पॉलिसी फॉर एजुकेशन तत्र समीक्षणं कृतं तत्र केवलं विस्तारः सञ्जातः। इदानीं महतः सौभाग्यस्य विषयो भवति यत् इदानीं 2020 मध्ये इदानीं नूतना नवीना शिक्षानीति अस्माकं पुरतः भाति। तत्र किं भवति तत्र विश्लेषणं कर्तुम् इदानीं समयः नास्ति यतोहि भवन्तः प्रायः 3वादनात् एव श्रवणं कुर्वन्ति। तथा चक्रवर्ती महोदयानां भाषणम् इदानीं श्रुतं मम भाषणं प्रचलति अतएव संक्षेपेण मया उच्यते तस्य परिशीलनं मया कृतं यथा उच्यते 5+3+3 चक्रवर्ती महोदय कथयतु मान्य किमपि भवति वा? जपेश मम बंदोपाध्याय मम वाणी श्रूयते? हाँ श्रूयते हाँ? श्रूयते श्रूयते हाँ अस्तु। किं अशुद्धम् उक्तं वा? बन्दोपाध्याय किं नाम भवति इदानीं पूर्वभाषणम् अस्माभिः श्रुतं? जपेश बंदोपाध्याय महोदयः। अस्यामेव अच्छा बन्दोपाध्याय नमस्कारः। इदानीं भवतां भाषणम् अस्माभिः श्रुतम्। अस्तु इदानीं किं भवति तत्रापि इदानीं विज्ञानम् अधिकृत्य मेट्रोलॉजी अधिकृत्य इदानीं भाषणं कृतं। कथं ते भवन्ति वैज्ञानिकाः भवन्ति संस्कृतेन कथं मंजु ललितं भाषणं प्रदायि अस्माकं कर्णगोचरी भूतं जातं वयं सर्वे आनन्दतुन्दिलाः। अस्तु इदानीं किं भवति 5 वर्षाणि यावत् प्री प्राइमरी एजुकेशन भवति तत्र वर्षत्रयं यावत् भवति 6, 7, 8 भवति माध्यमिकशिक्षा भवति ततः परं भवति 9, 10, 11 भवति 3, 5+3+3 भवति। ततः परं किं भविष्यति 4 वर्षाणि यावत् भविष्यति नाम महाविद्यालय शिक्षा भवति। इदानीं 4 वर्षाणि तत्र भविष्यति +2 सिस्टम् इदानीं वस्तौ भवति। इदानीं तत्र उच्यते कुत्र इदानीं संस्कृतस्य स्थानं भवति नूतन एजुकेशन पॉलिसी मध्ये। तत्र पूर्वं यथा आसीत् तथैव भवति उक्तं च तत्र संस्कृतस्थाने 3 लैंग्वेज फॉर्मुला तत्र यत् भवति त्रिभाषी सूत्रं तत्रापि आदौ मातृभाषया स्थानं वर्तते। यतोहि भवन्तः सर्वे जानन्ति मातुः मुखात् यत् श्रवणं करोति तत्र मातृभाषा भवति। मातृभाषायां ज्ञानं सरलतया हृदि प्रविशति अतएव मातृभाषा भवति। ततः परमपि अस्माभिः संस्कृतं नेतुं शक्यते यतोहि भारत संविधानस्य 8 शेड्यूल् मध्ये संस्कृतस्य स्थानं भवति। तन्मध्ये या भाषा वर्तन्ते भारतवर्षे तत्रापि अत्रापि संस्कृतेन ग्रहीतुं शक्यते। उच्चशिक्षायामपि फर्स्ट सब्जेक्ट भवति सेकेंड सब्जेक्ट भवति। अत्र किमपि वक्तव्यम् अस्ति यः खलु 8th कक्षात् आरभ्य यत् 10th 11th यावत् 9th 10th भवति तन्मध्ये अपि संस्कृतं नेतुं शक्यते तत्र कापि हानिः नास्ति। तथैव कॉलेज स्तरे नाम महाविद्यालय स्तरे इदानीं 4 वर्षाणि जातानि तत्रापि एकः मुख्यविषयः भवति अपरः गौणविषयः भवति। ये तावत् विज्ञानस्य छात्रः भवति सोऽपि द्वितीयविषयत्वेन संस्कृतं नेतुं शक्नोति ततः परं शक्नुवन्ति। ततः परं पीजी मध्ये स्नातकोत्तर कक्षायां यथा स्थानं पूर्वमासीत् अस्यामेव शिक्षानीतौ तस्य स्थानं तथैव कल्पितम् अस्ति। अतएव संस्कृतस्य श्रीहानि तत्र न सञ्जाता परन्तु भारतीय संस्कृते भारतीय विद्यायाः स्थानं वर्तते।
परन्तु इदानीं मया किमपि वक्तव्यम् अस्ति तत्र उच्यते अस्माकं भारतीयपरम्परायां 14 विद्यास्थानानि वर्तन्ते। अङ्गानि वेदश्चत्वारो मीमांसा न्यायविस्तर धर्मशास्त्रं पुराणं च विद्यातीर्था 14 विद्यास्थानानि विहाय उपवेदाः वर्तन्ते। ऋग्वेदस्य आयुर्वेद, यजुर्वेदस्य धनुर्वेद, गन्धर्ववेद सामवेदस्य गन्धर्ववेद, ततः परम् अथर्ववेदस्य स्थापत्यवेद इति 18 विद्यास्थानानि वर्तन्ते। अस्तेव 18 पुराणानि प्रतीकरूपेण वर्तन्ते। 18 अध्याया गीतायां वर्तते। 18 दिनानि यावत् युद्धं महाभारतस्य युद्धम् अभूत्। अतएव 18 संख्यानां महत्त्वं वर्तते तदेव। अस्तु, सा कथा भिन्ना भवति। इदानीं प्रकृतम् अनुसराम। तत्र विभिन्न यत् 18 विद्याः भवन्तु अथवा 14 विद्याः भवन्तु, एतानि विद्यास्थानानि विहाय अस्माकं प्रान्ते अस्माकं शास्त्रे 64 कलाः अपि वर्तन्ते। यदि 64 कलानाम् आङ्ग्ल अनुवादः क्रियते तत्र स्किल् भवति। इदानीं भारतसर्वकारस्य नूतनशिक्षानीतौ स्किल् डेवलप्मेण्ट् कौशलस्य शिक्षा अधिकतया भवतु तद्विषये इदानीं चर्चा जाता। या खलु बहुवर्षेभ्यः पूर्वम् अस्माकम् आचार्यैः कल्पितं 64 कला शिक्षास्थानेषु विद्यास्थानेषु। अतः 64 कलानां कथम् इदानीं परिष्कृतरूप वर्तते तदेव कथं संस्कृतेन अस्माभिः पूर्वं कृतं वर्तते। अस्मिन् अपि एकविंश शताब्द्यां तत्रापि अस्माभिः कर्तव्यं भवति। तत्तु 64 कलासु ये गौणाः भवन्ति तेषां चर्चा न क्रियते, परन्तु उच्यते नाटकं भवति, गायनं भवति, कवित्वं भवति। ये तावत् संस्कृतं नाम दैविभाग् अन्नाख्याता महर्षिः इति न्यायेन दैविभाग् भवति। अस्याः अनुसरणं कृत्वा अस्य सेवां कृत्वा इदानीं जनाः ज्ञानपीठपुरस्कारं प्राप्नुवन्ति। भारतसर्वकारे अपि इदानीं राष्ट्रपतिसम्मानभाजः भवन्ति। तत्र संस्कृतस्य उपासनं कृत्वा साहित्यस्य आराधनं कृत्वा तत्र जीविकार्थं बहु धनमपि लभ्यते। यथा काव्यं यशसि अर्थकृते व्यवहारविदे शिवेत रक्षते सत्यपरनिवृत्तये कान्ता संविततयोपदेशयुगे यथा मम्मटभट्टेन फणितं तथैव इदानीमपि काव्यरचनं कृत्वा नाटकरचनां कृत्वा साहित्य अकाडेमी पुरस्कारः लभते, प्राप्यते। ज्ञानपीठ पुरस्कारः प्राप्यते, पद्मश्री अनन्तरं राष्ट्रपतिसम्मानेन सम्मानिताः भवन्ति। अनन्तरं भवति लिपिकर्म। लिपिकर्म नाम कैलिग्राफी भवति। तस्मिन् दिने यथा इदानीं भवन्तः अवलोकयन्तु, कदाचित् अस्माकं पितृपादानां पुण्यतिथिः भवति। भोजनात् परम् अतिथिभ्यः अस्माभिः एकं गीतापुस्तकं दीयते। तस्मिन् समये अपि इयं परिपाटी आसीत्, परन्तु तस्मिन् समये मुद्रणालयः न आसीत्। अत एव जनाः लिपिकारान् नियुज्य गीता उपनिषद् प्रभृति पुस्तकानि तत्र लिपिकरणं कृत्वा वितरणं क्रियते स्म। परन्तु लिपिकारः लेखकः विद्वान् भवति, परन्तु लिपिकारः विद्वान् न भवति। यथा लेखकः ऑफिसर विद्वान् भवति, परन्तु कंप्यूटर ऑपरेटर अथवा टाइपराइटर टाइपिस्ट तथैव विद्वान् न भवति। अतएव बहवः प्रमादा लिपिकारेषु कृताः वर्तन्ते। परन्तु यः संस्कृतज्ञः भवति, यदि लिपिकारविद्यां सम्यक्तया जानाति, सोऽपि स्किल डेवलपमेंट द्वारा कुटुम्बपोषणं करिष्यति। इदानीं भवति अनुवादः। अनुवादस्य इदानीं बहु महत्त्वं वर्तते। एकं लघु उदाहरणं मया दीयते। मम कश्चन परिचितः वर्तते, तस्या पुत्री इदानीं स्वकुटुम्बं चालयितुं किं भवति, विदेशी कंपनी जनानां यद् भवति विज्ञापनं तस्य अनुवादः हिंदी भाषाया क्रियते। अतएव तथा कार्यम् आगतम्। इदानीं तस्य अधीने 5 जनाः केवलम् अनुवादकार्यं कुर्वन्ति। विज्ञापनानाम् आङ्ग्लभाषायां विज्ञापनं ते प्रेषयन्ति, वणिक् जनाः प्रेषयन्ति, कंपनी जनाः प्रेषयन्ति,
तस्य हिंदी भाषा अनुवादं कृत्वा भारते तस्य एडवर्टाइजमेंट विज्ञापनं भवति। अतएव अनुवाद कौशलं य जानाति इदानीं भारत सर्वकारस्य संस्कृत अकादेम्या भवतु अथवा साहित्य अकादेमी भवतु राष्ट्रीय संस्कृत अकादेमी भवतु वा इंदिरा गांधी नेशनल ओपन यूनिवर्सिटी भवतु अथवा राष्ट्रीय इंदिरा गांधी राष्ट्रीय कला केन्द्र भवतु सर्वेषाम् अनुवाद योजना वर्तते। अनुवादे प्रावीण्य अस्ति चेत् तर्हि वृत्तिर्लभ्यते इति पुस्तकायां भवति। ततः परं भवति ज्योतिषं वा गणितशास्त्रं भवति। इदानीं कोरोना मध्ये सर्वे प्रायः वृत्तिहीनाः भवन्ति। प्रायः ये तावत् सर्वकारवृत्तिं जनानां कृते वृत्ति प्रापकानां कृते मया न उच्यते, ये तावत् प्रैवेट् संस्था मध्ये कार्यं कुर्वन्ति। इदानीं कंपनी भवतु फैक्ट्री भवतु सर्वेषां स्थगनात् परं वृत्तिहीनाः भवन्ति। परन्तु ज्योतिष कदापि वृत्तिहीनः न भवति, वैद्योपि वृत्तिहीनः न भवति। अतएव रत्नस्य व्यापारं करोति, रत्न परीक्षणं करोति, सामुद्रिक शास्त्रं जानाति, शकुनशास्त्रं जानाति, पुनश्च गणकशास्त्रं जानाति चेत् तस्य कुटुम्बपालनस्य कृते किमपि कष्टं न भविष्यति। ततः परं भवति होटेल मैनेजमेंट तस्मिन् समये आसीत्, इदानीमपि होटेल मैनेजमेंट भवति। तत्रापि संस्कृतदृष्ट्या यदि अध्ययनं कृत्वा क्रियते कथं तावत् अट्टशूलानां संस्थापनं कथं भवति तद् ज्ञातुं शक्यते। इदानीं भवति मालाकरणं, पुष्पमालाकरणम्। इदानीं यत् आधुनिक संस्था भवति ब्यूटी पार्लर्। अतएव संस्कृते पुष्पमालायाः कथं सज्जीकरणं भवति भवन्तः जानन्ति। आन्ध्रदेशे भवतु तमिळ्नाडुदेशे कथं कियान् तस्य आकारः भवति, मालायाः आकारः भवति, तत्र कथं भवति, तत्रापि टेक्निक् भवति। इदानीं विवाहसमये एकस्मिन् तत्र विवाहकालेषु ये तावत् पुष्पकाराः भवन्ति ते एकस्मिन् समये सीजन् मध्ये तेषां यः आयः भवति वर्षं यावत् तेन आयेन कुटुम्बपालनं कुर्वन्ति। सा विद्या अस्माकं सनातनी आसीत्, चतुष्षष्टिकलायां वर्तते। अस्यापि प्रयोगः संस्कृतशास्त्रे आसीत्। उदाहरणपूर्वकं केवलं स्थालिपुलाकन्यायेन एकम् उदाहरणं मया प्रदीयते। यथा स्वप्नवासोत्तर नाटके वासवदत्ता दासीरूपेण पद्मावती गृहे तिष्ठति। अवसरसमये यतोहि सा पुष्प विद्यायां मालाकार विद्यायां प्रावीण्यं वदति स्म, तदानीं मालागुम्फनं करोति। मालागुम्फन समये तत्र औषधि अपि तत्र युज्यते। औषधिद्वयम् आसीत्। पद्मावत्याः कृते तत्र एकस्य औषधस्य नाम आसीत् सीमन्तवर्धनम्। अतएव वासवत्या कथयति एनमहं गुम्फयामि। अपरम् औषधि भवति सपत्नीवर्धनम्। एतत् न गुम्फयामि यतोहि मम पति जीवितः वर्तते। एवं प्रकारेण तत्रापि कथं सर्वेषां प्रयोगः भवति। पुनश्च वाद्ययन्त्राणां निर्माणः भवति। यतोहि वैदिककाले वाद्ययन्त्राणां महत्त्वम् आसीत्, आधुनिककाले भवति। इदानीं तु डीजे जातं, परन्तु माङ्गलिककार्येषु वाद्ययन्त्राणां साक्षात् प्रयोगः भवति। और दिग्विजयकाले अपि वाद्यपुष्पार्थम् इदानीं यथा ड्रम् इत्यस्य भवति, मिलिटरी जनानां कृते ड्रम् वादनं भवति अथवा तेषां कॉन्सर्ट् पार्टी भवति। तथैव अपि दिग्विजय समये युद्धवाद्यं तत्र वाद्यते। उदाहरणपूर्वकं वेणिसंहार नाटकस्य एकं मया उदाहरणं दीयते। तत्र कथयति चत्वारो वय मृत्युजा स भगवान्, चत्वारो वय मृत्युजो स भगवान्, चत्वारो वय मृत्युजः स भगवान्, कर्मोपदिष्टा हरि संग्रामाधर दीक्षितो नरपति पत्नी गृहीत। पौरभ्यः पशव प्रिया परिभव क्लेशोपशान्ति फलम् राजन्य उपमन्त्रणाय रसति स्फीतं यशो दुन्दुभि। अब राज्ञाम् आह्वानार्थम् इदं यशो दुन्दुभि स्फुरति। एवं प्रकारेण यथा देव्याः वर्णनं यदा भवति दुर्गासप्तशत्यां, तथापि यदा उभयपक्षयोः आक्रमणं भवति तत्रापि वाद्यानां वर्णनं तत्र वर्तते।
अत्रापि वर्तते। सुपकर्म भवति भीमः यदि सुपकर्म न जानाति स्म तर्हि अज्ञातवाससमये कदाचित् सः भूख्यायां तस्य प्राणः अवश्य अवगतः स्युः, परन्तु सब सुपकार्यं जानाति स्म, सुपकार आसीत्। तथैव नृत्यविद्यापि आसीत्, तत्रापि वर्णनं भवति। यदि बृहन्नला नाम अर्जुनः नृत्यविद्यां न जानाति स्म तर्हि तस्य कथं वा अज्ञातवासस्य गोपनीयता कथं वा स्यात्। एवं प्रकारेण तत्र अस्य वर्णना चतुष्षष्टिकलायां वर्तते। राजपुरुषाः सन्तः ते तु पृथक् पृथक् क्रमणि यथा अश्वविद्यायां भवतु गोपालनविद्यायां भवतु, तत्र नकुल अश्वविद्यायां सहदेव गोपालनविद्यायां पुनः शरेन्द्री यथा ब्यूटी पार्लर विद्यां जानाति, अतएव शरेन्द्री नाम द्रौपदी कस्य विराट राजस्य पत्न्याः अपि सुदेष्णायाः केशमण्डनं करोति स्म। एवं द्यूतमपि भवति तस्मिन् समये। इदानीं तु द्यूतं त्यक्तं वर्तते, द्यूतक्रीडासु अपि युधिष्ठिरनिपुणः आसीत्। एवं प्रकारेण यद्यपि छलदूतेन सह परास्तः, परन्तु सर्वे पाण्डवाः स्वस्व राजकार्यं विहाय अन्यासु वृत्तिषु नाम स्किल डेवलपमेंट कौशलेषु ते पारङ्गताः आसन्। अतएव आपत्काले एतत् सर्वं भविष्यति। एवं प्रकारेण वशीकरणमन्त्रं भवति, बाजीकरणं भवति। इदानीम् अमेरिकादेशे वैभवस्य पराकाष्ठा वर्तते। तत्र जनाः डीएजिंग कर्तुं कोटिपरिमित धनानि व्ययीकुर्वन्ति। तथैव भारतवर्षे अपि इयं परीक्षा सञ्जाता। यदा च्यवनमहर्षेः वृद्धत्वं जातं, गृहे नवीना अविवाहिता पत्नी वर्तते, अतएव अश्विनीकुमाराभ्यां यज्ञभागं दत्त्वा तत्तु परिणामरूपेण विनिमयेन यौवनं प्राप्तम्। अतएव पुनश्च डीएजिंग जातं, वृद्धः पुनः युवाः सञ्जात। एवं प्रकारेण अस्माकं पौराणिक समये भारतवर्षस्य विमानशास्त्रं भवतु अथवा आयुर्वेदं भवतु, इदानीं कोरोना समये आयुर्वेदस्य अपि महत्त्वं वर्तते। इदानीं यत् वात् अस्माभिः पीयते कोरोना निवारणार्थं वा कोरोना प्रतिकारार्थं, कोरोना न भवेत् इति, तदपि आयुर्वेदस्य दानं भवति। इदानीम् आयुर्वेदं जीविकां कृत्वा भवतां पुरतः वर्तते रविशंकर महोदयाः भवन्तु, पतञ्जलि संस्थानं भवतु, ते इदानीं कोटिपतयः सञ्जाताः। यतोहि आयुर्वेदम् आश्रित्य देशी औषधस्य प्रयोगं कृत्वा एतत् सर्वं किं भवति अस्माकं चतुष्षष्टिकलायां वर्तते। तदेव नूतनशिक्षानीतौ स्किल डेवलपमेंट सर्वम् आगच्छति। इदानीं संस्कृतज्ञानं कृते वर्तते यत् एतेषु अस्माभिः किम् आचरणीयं, किं वा करणीयं, का विद्या स्थापनीया। इदानीम् अस्माकं संस्कृतज्ञानं कृते अस्माकम् इदानीं चैलेंजेस वर्तते, संभावना वर्तते। नूतन शिक्षानीतेः अध्ययनं कृत्वा संस्कृतस्य कुत्र कुत्र अस्य स्थानं स्यात् तत् करणीयम्। इदानीं नूतन शिक्षानीतौ मूल्यशिक्षाया अपि प्रसारः स्यात्। अस्माकं संस्कृतवाङ्मयं केवलं मूल्यशिक्षायां वर्तते। केवलम् एकमेव पद्यं स्वस्य जीवनस्य परिवर्तनं करोति। यथा मया उच्यते भोजप्रबन्धे वर्तते, एकमेव पद्यं मुञ्जस्य चरित्रं परिवर्तितम्। भोजलिखित पंचवर्षीयस्य बालकस्य भोजस्य पत्रं पठित्वा राज्यं त्यक्त्वा मुञ्ज वानप्रस्थं नीत्वा गतवान्। सासीत् यत्पद मान्धाता च महीपति कृतजगालङ्कार भूतो गतः सेतुर्जेन महो दधौ विरचित वासुदशस्यान्तक अन्ये चापि युधिष्ठिर प्रभृतय जाता दिवं भूपते नैके नापि समं गता वसुमती मुञ्जस्त्वया यस्य। एवं प्रकारेण इदानीम् अस्मिन् पद्ये युगत्रयस्य चतुर्णां युगानां वर्णनं जातम्।
सत्ययुगे मान्धाता आसीत् इदानीं वसुमती अत्रैव वर्तते परन्तु मान्धाता क्व गतः न कश्चित् जानाति स्वर्गं गतः। पुनश्च त्रेतायुगे रामः विग्रहवान् धर्म आसीत् परन्तु इदानीम् अयोध्या नगरी रोदिति रामोऽपि नास्ति। पुनश्च द्वापर युगे कृष्ण आसीत् युधिष्ठिर आसीत् सर्वे द्वारकापुरीम् अथवा हस्तिनापुरीं त्यक्त्वा सर्वे गतवन्तः। इदानीं कलियुगे हे मुञ्ज इदानीं त्वया अहं व्यापादितः मम मृत्युअनन्तरं मया एवम् अनुमन्यते इयं पृथिवी भवता सह भवतां मृत्युः भविष्यति इयं पृथिवी भवता सह गमिष्यति इति मे वति वर्तते अन्यथा कथम् अहं भवतां व्यापादितः। एतत् पद्यं पठित्वा मुञ्जस्य हृदयं परिवर्तनं भवति गच्छति। एकमेव पद्यं तर्हि व्यक्तित्वस्य कथं परिवर्तनं करोति। परन्तु इदानीं कलियुगः भवति। कलियुगे किं भवति? कलियुगे बहु इदानीं वयं सर्वे भौतिकवादिनः, धनस्य चिन्ता वर्तते और व्यावहारिकता यत् भवति अस्माकं मूल्यशिक्षायां तत्र तथा प्रसारः नास्ति। इदानीं नवीनशिक्षानि तु कथं मूल्यशिक्षा भविष्यति, मूल्यशिक्षाद्वारा कथं व्यक्तित्वस्य परिवर्तनं भविष्यति तद्विषये अपि चर्चा वर्तते। तत्तु सर्वं करणीयम् अस्माभिः। तर्हि संक्षेपेण एवं वक्तुं शक्यते नूतन शिक्षानीतिद्वारा कथम् अस्माकं संस्कृतेः रक्षणं, भारतस्य प्रतिष्ठे द्वे संस्कृतिस्तथा संस्कृतद्वारा संस्कृतं केवलं यथा उक्तं भाषा न भवति, संस्कृतोऽपि विषयः भवति। संस्कृतभाषाद्वारा सर्वाणि शास्त्राणि रचितानि, आयुर्वेद भवतु, ज्योतिष भवतु, तर्कशास्त्रं भवतु, संस्कृतभाषा माध्यमेन एते विषयाः। पुनश्च संस्कृतोऽपि एकः विषयः भवति, विषयोऽपि भवति, अन्येषां विषयाणां परिप्रकाशनार्थम् इयमपि भाषा भवति। अत एव भाषात्वेन पुनश्च विषयत्वेन अस्याः भाषायाः वा अस्य संस्कृतस्य महत्त्वं परिवर्तति। तदेव इदानीं विदुषाम् इदं कार्यं भवति। समग्र शिक्षानीत्याः आलोडनं कृत्वा संस्कृतस्य कथं परिवर्तनं स्यात्। अन्यच्च इदानीं या चतुष्षष्टिकला अस्माभिः विस्मृता, कथं तासां कलानाम् इदानीं सर्वकारः कथयति स्किल् डेवलपमेंट करणीयम्। वृत्ति सर्वकार सर्वान् वृत्तिं न दास्यति, स्वस्य वृत्तेः अन्वेषणं स्वयमेव कर्तव्यम्। उदाहरणार्थं वयं कुर्मः, अदं संस्कृतज्ञाः सर्वे स्वाभिमानिनः। तदानीं वैदिककाले पुत्रवृत्तिः आसीत्, गुरुकुले सर्वे तेषाम् आवश्यकता एव आवश्यकतायाः एव तस्याम् आवश्यकता न्यूना एव भवति। परन्तु सन्तोषः सर्पाः भवन्ति पवनं न चतुर्बलास्ते शुष्कैः तृणैर्वनगजा बलिनो भवन्ति कन्दैर्फलैर्मुनिवराः गमयन्ति कालं सन्तोष एव पुरुषस्य परं ज्ञानं। तेषां सन्तोषः आसीत्। अत एव वैदिकाः मन्त्रद्रष्टारः वेदं दृष्टवन्तः। अनन्तरम् आदिकवि वाल्मीकि रामायणं विरचयामास, व्यास अष्टादश पुराणानि, महाभारतं, ब्रह्मसूत्रं रचयामास। सर्वम् एतत् आरण्यशास्त्राणि आरण्यकानि भवन्ति, ऋषीणां रचना भवति। तत्र तु सन्तोषे। अत एव कथं सन्तोषः स्यात्, कथं धनाय लुलुपता न स्यात्, एतत्तु अस्माभिः भाव्यम्। अत एव कोरोना काले अपि वयं सर्वे दुष्टाः। संस्कृतज्ञानं प्रायः किमपि कष्टं न भवति। ज्योतिषात् ते धनार्जनं कुर्वन्ति, कर्मकाण्डं कृत्वा अपि धनोपार्जनं भवति, वास्तुशास्त्रस्य जीविकां कृत्वा तदपि भवति। इदानीम् अनुवादं कृत्वा बहवः जीविकोपार्जनं कुर्वन्ति। परन्तु अन्याः स्किल् डेवलपमेंट कृते या चतुष्षष्टिकला वर्तते, इदानीं स्किल् नवीनशिक्षानीतौ चतुष्षष्टिकलानां प्रसार प्रचार आवश्यकः इति केवलं भवतां हृदयेषु
बीजस्थापनं कृत्वा तस्य पल्लवनार्थम् अवसर मया दत्तः भवतां चिन्तनम् अस्माकं प्रेरणास्रोतांसि भविष्यति इति उक्त्वा विरमामि। धन्यवादाः महोदयाः, बहुशः धन्यवादाः भवते। अत्र भवद्भिः अतिसम्यक्तया संस्कृतस्य महत्त्वं, तस्य साम्प्रतिककाले यत् महत्त्वमस्ति तत् व्याख्यायितं। सम्प्रति या नूतना शिक्षानीतिः आगता सा कथं पूर्वकालिक संस्कृतशिक्षापद्धत्या सह सम्बद्धा अस्ति इत्यपि भवद्भिः व्याख्यायितं। पुनः भारतसर्वकारस्य प्रयत्नः सम्प्रति नूतनशिक्षानीत्यां कौशलविकासे दृश्यते, किन्तु तस्य कौशलविकासस्य पूर्णतया वर्णनम् अस्माकं संस्कृतशिक्षानीत्यां पूर्वकालिकसमये एव आसीत् इति भवद्भिः अस्माकं मध्ये उपस्थापितं। यद् अस्माकं सौभाग्यमस्ति, भवतां मुखारविन्देन वयं श्रुतवन्तः। अस्माकं पूर्वतनी संस्कृतशिक्षानीतिः कौशलविकासयुक्ता एव आसीत्। सा चतुष्षष्टिकलायुक्ता शिक्षा अस्माकं संस्कृते भवति स्म। भवद्भिः एतत् सम्यक्तया विषयः व्याख्यायितः। पुनः अस्माभिः चतुष्षष्टिकला सा शिक्षा स्मरणीया एव इति भवद्भिः उक्तम्। अतः अस्माकं मध्ये एषः विषयः विशिष्टः विषयः अस्ति, यः विषयः अस्माभिः विगतः अस्माभिः वयं यस्य विषयस्य वयं स्मरणं न कृतवन्तः, अस्माकं स्मरणे न अस्ति, तस्य वयं स्मरणं कृत्वा सा चतुष्षष्टिकलायुक्ता विद्या संस्कृतस्य अस्माकं ज्ञाने भवेत्। इदानीं भवतां पुनः बहुशः हार्दिकं धन्यवादं दत्त्वा इदानीम् अध्यक्षीय उद्बोधनस्य कृते अहं किञ्चित् मया उच्यते। आं महोदय। इदानीं संस्कृतभारतीद्वारा अयं कार्यक्रमः आयोजितः। संस्कृतभारतीद्वारा नवप्रयोगाः इदानीं क्रियन्ते। ते सर्वा एव क्रियाः सफलाः भवन्ति। इदानीं सर्वे बहवः संस्कृतविभागे पठन्ति स्म, परन्तु संस्कृतभाषया वक्तुं न प्रभवन्ति स्म। इदानीं संस्कृतज्ञाः सर्वे इति संस्कृतेतर अन्यविषयकाः ये विद्वांसः भवन्ति संस्कृतेन वक्तुं पारयन्ति। संस्कृते अन्यभाषासु लिखित ग्रन्थानाम् अनुवादः अपि संस्कृतभारतीद्वारा क्रियते। अत एव संस्कृतस्य प्रचारप्रसाराय, भारतीय संस्कृते रक्षणाय उत्साह संस्कृतभारतीद्वारा प्रदत्त अवश्य सर्वे कार्यकर्तारः अहमपि भवामि। सर्वे एव वन्दनीयाः, सर्वे अपि धन्यवादारः। अत एव तेषां प्रतिनिधिरूपेण अस्माकं वर्तन्ते प्रोफेसर् चन्द्रकान्त शुक्लमहोदय अत्रत्य। तत्र तु केन्द्रमध्ये सर्वे वर्तन्ते, कामत्प्रभुतः ये वर्तन्ते। सर्वे ये तु भारतीय संस्कृतिं जागरयितुं संस्कृतमाध्यमेन प्रयत्नं कुर्वन्ति। एतादृश प्रयत्न कृतवद्भ्यः सर्वेभ्यः मे नतितति। सर्वेषां बहु भूरि प्रशंसा क्रियते इति उक्त्वा विरमामि। मध्ये शैलसमिश्र महोदय सर्वे बन्धवः दृश्यन्ते। सर्वान् अपि अहं मम नतिं तत्र प्रसार्य पुनः विरमामि। धन्यवादः। धन्यवादाः महोदयाः, बहुशः भवतां धन्यवादः। इदानीं कार्यक्रमस्य अग्रे अस्य कार्यक्रमस्य इदानीम् इतः परम् अध्यक्षीय उद्बोधनस्य कृते अहम् अत्र उपस्थिताः ये महोदयाः सन्ति, अस्माकं कार्यक्रमस्य अध्यक्षाः, ते महोदयाः सन्ति माननीयाः सम्पूज्याः श्रीमतः प्रोफेसर् डॉक्टर चन्द्रकान्त शुक्ल महोदयाः। अहं तान् महोदयान् अध्यक्षीयोद्बोधनस्य कृते सादरं प्रार्थयामि। महोदयाः। अन्तर्जाल माध्यमेन सप्ताहपर्यन्तं यः कार्यक्रमः
प्राचलत् तस्य सम्प्रति समारोह सत्रमस्ति। सम्प्रति द्वौ विशिष्टौ विद्वांसौ अत्र उपस्थितौ आस्ताम्। द्वयोः यत् व्याख्यानमासीत् तेन वयं तृप्ताः न स्मः। वस्तुतः मान्यः जपेश बंदोपाध्यायः यस्य विषयः आसीत् प्रौद्योगिकी इति संस्कृतं च, सः तु बहु उत्कृष्टं किञ्चित् उक्तवान्। मध्ये एव तस्य कट् जातम् आसीत्। अहं कथयामि, यन्त्रस्य यन्त्रणा भवति एव मध्ये मध्ये, परन्तु तस्य यद् वक्तव्यमस्ति तत् पूर्णं न जातमस्ति। यदि ते शृण्वन्ति तदा अस्माकम् अनुरोधः भविष्यति यत् पुनः कस्मिन्नपि दिवसे वयं तेन सह वार्तां कृत्वा निर्धारितं करिष्यामः। ते पुनः स्वविषयं किञ्चित् अवशिष्टमस्ति तस्य प्रतिपादनं करिष्यन्ति। तेषाम् एकं यत् वाक्यमासीत् तेन अहम् अतीव प्रभावितः। सः उक्तवान् यत् अस्माकं संस्कृते यत् ज्ञानमस्ति तत् अपौरुषेयमस्ति। अपौरुषेय विषये तेन किञ्चित् भिन्नतया व्याख्या दत्ता अस्ति। सः उक्तवान् एफर्ट्लेस् इति। वयम् अपौरुषेय इत्यस्मिन् विषये किञ्चित् वदामः, परन्तु एफर्ट्लेस् इति शब्दः यः अस्ति सः तु नूतनः एव शब्दः। अपौरुषेय इति शब्दस्य अभिप्रायरूपेण सः उक्तवान् यत् पूर्वं ज्ञानं विपणिनिमित्तं नासीत्। स्वयं महाकविः कालिदासः अपि कथयति यत् तं ज्ञानपर्ण्यं वणिजः वदन्ति। ये ज्ञानस्य आपणिकाः भवन्ति ते वणिक्कार्यं कुर्वन्ति इति। इत्थं तेन बह्व्यः शाखाः उल्लिखिताः यत्र कथम् अस्माकं संस्कृते एताः सर्वाः अपि शाखाः सन्ति। तेन यत् प्रदर्शितं तत्तु अद्भुतम् आसीत्। अस्माभिः अपि बहूनि स्थानानि दृष्टानि सन्ति, परन्तु तत्र किं वैशिष्ट्यम् अस्ति अस्य प्रतिपादनम् एते कृतवन्तः सन्ति। निश्चयेन वयं कृतकृत्याः स्मः। वस्तुतः मत्पार्श्वे अपि एका सूची अस्ति, परन्तु अधुना तु समयः जायमानः अस्ति। यत् एषा सूची एतादृशी अस्ति यत् पूर्वं केन प्रकारेण विद्यारूपेण कति शास्त्राणि आसन्, तत्र प्रौद्योगिकी दृष्ट्या ये विषयाः आसन्, परन्तु अधुना नैव कथयामि। पुनश्च एका अन्या अपि सूची अस्ति यत्र तकनीकी दृष्ट्या याः विद्याः सन्ति, व्यावसायिक दृष्ट्या याः विद्याः सन्ति, तासामपि उल्लेखं सम्प्रति नैव करोमि। अस्माकं अनुजः प्रोफेसर् गंगाधर पंडा महोदय तु अतीव विशिष्टः विद्वान् अस्ति। सः यस्मिन् विषये अपि वयं कथयामः तस्मिन् विषये प्रतीयते यत् तस्यैव प्रामाणिकः विद्वान् एषः अस्ति। तस्य कृते अद्य समयः यः दत्तः आसीत् सः पूर्णः नासीत्। निश्चयेन तस्य तु अहं बहुवारं व्याख्यानं श्रुतवान् अस्मि, परन्तु कदापि तृप्तिः न जायते। अस्तु, एषः महोदयस्तु अस्माकं झारखण्डस्यैव अधुना सञ्जातः अस्ति। न्यूनातिन्यूनं वर्षत्रयपर्यन्तम् एषः भविष्यत्येव। पुनः तस्य व्याख्यानं वारं वारं वयं श्रोष्यामः। अस्तु, अस्मिन् समारोह सत्रे अनेके विद्वांसः, अनेके ये अस्माकं क्षेत्रस्य न सन्ति तेपि उपस्थिताः सन्ति। तेषां सर्वेषां
अहम क्षेत्राध्यक्ष रूपेण अभिनन्दनं करोमि, तेषां प्रति कृतज्ञतायाः ज्ञापनं करोमि। अस्तु, एषः कार्यक्रमः समाप्तः सम्प्रति, परन्तु एषः कार्यक्रमः समाप्तः नास्ति। वस्तुतः अस्य कार्यक्रमस्य अधुना आरम्भः जायमानः अस्ति। अग्रे अपि इत्थमेव कार्यक्रमाः भविष्यन्ति इति वयं पुनः एतेषां व्याख्यानं शृणुमः। एतावदेव उक्त्वा अहं विरमामि। धन्यवादाः। वयं निश्चयेन कृतकृत्याः जाताः। धन्यवादाः। धन्यवादाः महोदयाः। इदानीम् अहम् अन्ते कार्यक्रमस्य अन्ते धन्यवाद ज्ञापनार्थम् अहं श्रीमन्तं पृथ्वीराजमहोदयं सादरं प्रार्थयामि यत् भवन्तः अस्मिन् कार्यक्रमस्य अन्ते ये महोदयाः अत्र आगतवन्तः तेषां सर्वेषां कृते धन्यवाद ज्ञापनं कुर्वन्तु इति निवेदनम्। सर्वान् अहं नमस्करोमि। भवन्तः मह्यं धन्यवादार्थम् अवसरं दत्तवन्तः। मम सौभाग्यं संस्कृतसप्ताहे ये अस्माकं सप्तदेशेभ्यः सर्वे संलग्नाः सन्ति। ते सर्वे अभिनन्दनीयाः। किन्तु अस्माकं एका औपचारिकता भवति एव। वयं सर्वे संस्कृतानुरागिणः स्मः। संस्कृतानुरागिणः पुनः प्रायः सर्वे संस्कृतछात्राः, संस्कृताध्येतारः, अध्यापकाः। अस्माकं तु कर्तव्यम् एव अस्ति कार्यकरणम्। अतः स्वयं कृते स्वयं धन्यवादं वदामः चेत् तो आनन्दः तथा तावत् न भवति। किन्तु तथापि संस्कृतभारत्याः पक्षतः वयं सर्वे यत् कार्यक्रमं कृतवन्तः, पुनः अत्र अस्माकं ये ज्येष्ठाः सन्ति, संस्कृतस्य विद्वांसः सन्ति, संस्कृतजीवनम् एव तेषाम् अस्ति। तपोरूपाः सन्ति ते सर्वे। तान् सर्वान् दृष्ट्वा एव प्रेरणां वयं प्राप्नुमः। तादृशेभ्यः सर्वेभ्यः अत्र प्रारम्भतः 31 दिनाङ्कतः इदानीं पर्यन्तं ये केपि अस्माकं मार्गदर्शनं कृतवन्तः, योजनां कृतवन्तः, तेभ्यः सर्वेभ्यः अहं धन्यवादं ज्ञापयामि। अद्य तन् कार्यक्रमे अस्माकं ये ज्येष्ठाः मान्याः श्रीमन्तः कुलपति महोदयः एवं अस्माकं श्रीमन्तः जपेश बन्द्योपाध्याय महोदयः, एतेषां जीवनं दृष्ट्वा एव वयं प्रेरणां प्राप्नुमः। एतेषां सर्वदा किमपि जीवन उपयोगी विषये स्वाध्यायः प्रचलन् भवति। अतः एते स्वस्वाध्याय कालतः अमूल्यं समयं निष्कास्य अस्मान् संस्कृतानुरागी जनान् प्रेरयितुं मार्गदर्शयितुम् आगताः अमूल्यं समयं दत्तवन्तः, मार्गदर्शनं कृतवन्तः। एतेभ्यः सर्वेभ्यः अहं धन्यवादं ज्ञापयामि। पुनश्च ये केपि इदानीं पर्यन्तं 7 दिवसेभ्यः ततोपि पूर्वं योजनां कर्तुं ये साहाय्यं कृतवन्तः, तकनीकी विषये ये अस्माकं अस्मिन् संस्कृतसप्ताहे मार्गदर्शनं कृतवन्तः, योगदानं दत्तवन्तः,
धन रूपेण, समय रूपेण एवं ज्ञान रूपेण यथा कथञ्चित् अपि ये अस्माकं कृते मार्गदर्शनं कृतवन्तः तेभ्यः सर्वेभ्यः अहं धन्यवादं ज्ञापयामि। इतोपि संस्कृत सप्ताहे एक प्रसन्नतायाः विषयः, योजना संस्कृत सप्ताहात् पूर्वं यदा योजनां कुर्वन्तः आस्म तदा चिन्तनम् आसीत् यत् कथं भविष्यति, किन्तु एतावत् उत्तमरीत्या एषः कार्यक्रमः सम्पन्नः। एतस्मिन् कार्यक्रमे प्रायः 400 जनाः सहभागं स्वीकृतवन्तः। पुनः प्रतियोगितायां शताधिक प्रतिभागिनः आसन्, सम्पूर्णदेशात् आगताः इति प्रसन्नतायाः विषयः। तेभ्यः सर्वेभ्यः प्रतिभागिनेभ्यः अपि अहं धन्यवादं ज्ञापयामि। यथा कथञ्चिदपि ये प्रचारं कृतवन्तः एतस्य कार्यक्रमस्य, एतेषां कार्यक्रमाणां समाचारपत्रे एवं सोशल मीडिया माध्यमेन एतेभ्यः सर्वेभ्यः अहं धन्यवादं ज्ञापयामि। धन्यवादः महोदय। धन्यवादाः महोदयाः। सम्प्रति अहं शान्तिमन्त्रं कारयितुं, शान्तिमन्त्रं कर्तुं श्रीमन्तं राम अचल महोदयं सादरं निवेदयामि यत् महोदयाः भवन्तः शान्तिमन्त्रम् अन्ते कुर्वन्तु इति निवेदनं। श्रीमन्तः राम अचल महोदयाः। नमो नमः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्ति। सर्वेभ्यो नमो नमः। आं नमो नमः महोदय। सर्वेभ्यः नमः, धन्यवादाश्च। पुनः पूर्णमेवावशिष्यते अधुना अस्ति, अत एव एषः कार्यक्रमः अग्रे अपि प्रचलिष्यति इति। भवतु, अद्य समापनं जातं। धन्यवादाः सर, धन्यवादाः प्रणमामि महोदयाः। सर्वे धन्यवादाः। वयं मिलामः पुनः पञ्चवादने। धन्यवादः महोदय। नमो नमः महोदयः।